देवता ब्रह्मबीजं भक्तिः शक्तिः ज्ञानवैराग्ये कीलकं मम यजमान श्रीमद्भगवत्प्रसाद सिद्ध्यर्थं पाठे विनियोगः। नारदते नमस्ते बृहति छन्दसे नमः मुखे श्रीकृष्णपरमात्मदेवतायै नमः हृदि ब्रह्मबीजाय नमः गुह्ये भक्तिशक्तये नमः पादयोः ज्ञानवैराग्यकीलकाय नमः नाभौ सर्वांगे। ओम नमो भगवते वासुदेवाय। ओम क्लां हृदयाय नमः। ओम क्लीं श्री स्वाहा। ओम क्लूं शिखायै वखट्। ओम क्लीं कवचाय हुं। ओम क्लूं नेत्रत्राय घटो। ओम क्लः अस्त्राय फट। ओम क्लां अंगुष्ठाभ्यां नमः। ओम क्लीं तर्जनीभ्यां नमः। ओम क्लूं मध्यमाभ्यां नमः। ओम क्लीं अनामिकाभ्यां नमः। ओम क्लूं कनिष्ठिकाभ्यां नमः। ओम क्लः करतलकरपृष्ठाभ्यां नमः। अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि अस्ति स्वस्तरुणीकराग्रविगलत् कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुनादुलहरी निर्बाध निर्व्याकुलम् स्रस्तनिबद्धने विविलसत् गोपी सहस्रावृतम् गोहस्तान्यस्तनतापवर्गमखिलो दारं किशोराकृति कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत माहात्म्यं। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथासुतम्। अथ प्रथमोत्सवः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुभाव पुत्रेति तन्मयतया तरमोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनम् अभिवाद्यं महामतिम् कथामृतरसस्वादकुशलः सौनको ब्रवीत्। श्रीसौनक उवाच अज्ञानध्वान्तविध्वंसो कोटिसूर्यसमप्रभ सूताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चासुरताङ्गतः क्लेशाक्रान्तश्च तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनम् कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदम् प्रयक्षते गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। श्रीसूत उवाच प्रीतिः सौनकचित्ते ते यतो भज्यविचार्य च सर्वसिद्धान्तनिष्पन्नं संसारोभयनाशनम्। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकम् तदहं ते विधास्यामि सावधानतया शृणु। कालभ्यालमुखग्रासो त्रासनिर्णासहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भाषितम्। एतस्माद् परं किञ्चिन् मनः शुद्धेन विद्यते जन्मान्तरे भवेत् पुण्य
पुण्यं तदा भागवतं लभेत् परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्रौ समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः तथा सुधां प्रयक्षस्व गृहीत्वैव सुधामिमाम् एवं विनिमये जाते सुधाराज्ञा प्रपेयताम् प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम् क्वस्वधा क्वक्कधा लोके क्वक्काचः क्वं मणिर्महान् ब्रह्मरात्रौ विचार्यैवं तदा देवाञ्जहासः अभक्तांस्तांस्रविज्ञाय न ददौ सा कथामृतम् श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्ष्य पुराधातात्पि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत् साधनान्यजः लघून्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययोः मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनाश्रवणात् सद्यो वैकुण्ठफलदायकम् सप्ताहेन सुतं चैतत् सर्वथा मुक्तिदायकम् सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धाच्युतमेतस्वरर्षिणा सप्ताहश्रवणविधिः कुमारेस्तस्य भासितः श्रीशौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्तिरस्य च निरस्रवे कुतः प्रीति संयोगः कुत्र तैः सह श्रीसूत उवाच अत्र ते कीर्तयिष्यामि भक्तयुक्तं कथानकम् सुखेन मनयप्तवक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारो ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशस्तत्र नारदम् श्रीकुमारावूचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणम् श्रीनारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् स एवमादिषु तीर्थेषु भ्रममाणायतस्ततः नापश्यं कुत्रचित् क्षर्म मनसन्तोषकारकम् कलिना धर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकाः कूटभाषिणः मन्दाः सुमन्दमतयो मन्दभाग्यायुपद्रुता पाखण्डा निरताः सन्तो विरक्ताः स्वपरिग्रहाः तरुणी प्रभुताज्ञेः श्यालको बुद्धिदायकः कन्या विक्रीणो लोभात् दम्पतीनां च कल्कनम् आश्रमायमना रुद्रास्तीर्थानि सरतस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वा नलेनाद्या साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन् अवनीमहम् यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एकातो तरुणे तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःस्वस्तन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः दश दिक्षु निरीक्षन्ते रक्षितारं निजं वपुः बीज्यमाना सतस्तिभिर्बोधमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेनो तदन्तिकम् मां दृष्ट्वा चोदिता बाला विह्वला च प्रविद्वचः श्रीबालोवाचो भो भो साधो क्षणं तिष्ठ मञ्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा हरं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद्भूरि भवतो दर्शनं तदा श्रीनारद उवाच काशी त्वं काभिमौचे मा नार्यः काः पद्मलोचनाः
वद देवी सविस्तारं स्वस्थदुःखस्य कारणम् श्रीबालोवाचो अहं भक्तिर्तिख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानो कालयोगेन जर्जरौ गंगाद्याः सरितश्चैमा मत्सेवार्थं समागता तथापि न च मे श्रेया सेविताया सुरैरपि इदानीं शृण्वद्वार्ता संजितस्त्वं तपोधन वार्ता मे विदताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविणे साहं मृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलिर्योगात् पाखण्डैः खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दता वृन्दावनं पुनः प्राप्य नवीने वस्वरूपिणी जाताहं युवती सम्यक् पृष्ठरूपा तु साम्प्रतम् इमौ तु सयितावत्र सुतौ मे क्लिश्चतश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरढत्वं समायातौ तेन दुःखेन दुःखिता साहं तो तरुणे कस्मात् सुतो वृद्धाभिमौ कुतः त्रयाणां सहचारित्वां वैपरीत्यं कुतस्थितम् जटघटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानुषा भगनयोपदयोगनिधे धीमन् कारणं चात्र किं भवेत् श्रीनारदुवाचो ज्ञानेनात्मनि पश्यामि सर्मे तत्त्वमानघे न विषादस्त्वया कार्यो हरीशं ते करिष्यति श्रीसूतवाचो क्षणमात्रेण तद् ज्ञात्वा वाक्यमुचे मुनीश्वरः श्रीनारदुवाचो तुलस्वावहितबाले युगोऽयं दारुणकली तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते शाठ्यदुष्कर्मकारिणः ये छन्दो विषेदन्ति बृहस्रन्ति ह्य साधवः दत्ते धैर्यं तु यो धीमान् सधीरः पण्डितोऽथवा अस्पृश्यानवलोक्येयं शेषभार्यकरीधरः वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते त्वापि सुतैः साकं कोऽपि गच्छति साम्प्रतम् उपेक्षितानुरागान्धरजरजत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणेन वा धन्यं वृन्दावनं तेन भक्तिर्नित्यति यत्र च तत्रेमौ ग्राहका भावान्नाजरामपि मुञ्चत किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयो भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यसुचिक्कले प्रवृत्ते तु कलौ सर्वसारा कुत्र गतो महान् करुणापरेण हरणाप्यधर्मः कथमिच्यते यदायमं मे संशयं चिन्ति तद्वाचा सुखिता स्म्यहम् श्रीनारदुवाचो यदि पृष्टस्त्वया बाले प्रेमतस्त्रमणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् च मां त्यक्त्वा शुभदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्गजे राज्ञादीनवक्षरणं गता नामया मारणीयोऽयं सारङ्गा इव सारभो यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसम् विष्णुराता स्थापितवान् कलिजानां सुखाय च कुकर्माचरणमासारो सर्वतो निर्गतो धुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथा सारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिकारूरवाज्जना तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधो महालोभो दृष्ट्याव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसा साच्चया लोभात् दम्पात् पाखण्ड संश्रयात् शस्त्रानभ्यासनाच्चैव ध्यानयोगफलं गतम् पंडितास्तु कलत्रेणो रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने नहि वैष्णवता कुत्रो सम्प्रदायो पुरस्सरा एवं प्रलयतां प्राप्तो वस्तुसारस्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तो पुण्डरीकाक्ष सहते निकटे स्थितः श्रीसूतुवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूया श्रूयतां दक्ष शौनक श्रीभक्तिरुवाचो सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम् जयति जगति माया यस्य काया धवस्ते
बचर रचन में कम केवलम चाकलैया ध्रुव पदम पियातो यत् कृपातो ध्रुवोऽयं सकल कुशल पात्रम ब्रह्मपुत्रम नतास्मि। जय जय श्रीमद् भागवते महापुराणे उत्तरखंडे जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद् भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोत्सवः श्री बालकृष्णो चरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ तृतीयोत्सवः श्रीनारदवाचो वृथा खेदेशे बाले अहो चिन्तातुरा कथम्। श्रीकृष्ण चरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात्। पालिता गोपसुन्दर्या श्रीकृष्णा ग्वापिनो गतः। त्वं तु भक्तिप्रिया तस्य सत्तं प्राणतोऽधिका। दयाहूतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादित्रियुगे बोधो वैराग्यो मुक्तसाधकौ। कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणे। इति निश्चित्य चतुरूपं सद्रूपां त्वां ससर्जः। परमानन्दचिन्मूर्ति सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। तां तदा ज्ञापयात् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूधरस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाभिमो। भूषणं स्वेन रूपेणो वैकुण्ठे त्वं करोसि च। भूमो भक्तविपोषायाक्षाया रूपं त्वया कृतम्। मुक्तिं ज्ञानं विरक्तिं च सा कृत्वा गता भुवि। कृतादित्वा परश्यान्तं महानन्देन संस्थिता। कलो मुक्तिक्षयं प्राप्ता पाखण्डा मयि पीडिता। तदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैवो मुक्तिरायाति याति च। पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षादः कलो मन्दो वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्चत्वामुपायं चिन्तयाम्यहम्। कल्नासदृशः कोऽपि युगो नास्ति वरानने। तस्मिंस्तां स्थापयिष्यामि गेहे गेहे जने जने। अन्नधर्मास्तिरस्कृत्यो पुरस्कृत्य महोत्सवान्। तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। तद्वन्नास्ते जीवा भविष्यन्ति कलाभिः। पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेद भक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनाशं स्वप्नेऽप्यम्बलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा। भक्तियुक्तो मनस्कानां स्पर्शनेन न प्रभुर्भवेत्। वेदश्च न ज्ञानेनापि कर्मणा। हरिरेषाद्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मशास्त्रेणो भक्तौ प्रीतिर्हिजायते। कलौ भक्तिर्भक्त्या कृष्णः पुरस्थितः। भक्तिद्रोहकरा ये च ते सीदन्ते जगत्त्रये। दुर्वासा दुःखमापन्ना पुरा भक्ताभिनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः। अलं ज्ञानकथालापेर्भक्तिरेकैव मुक्तिदा। श्रीसूतुवाच इति नारद निर्णीतो स्वामाहात्म्यं निशम्यसा। सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। श्रीभक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला। न कदाचित् मुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मदबाधाध्वंसितक्षणात्। पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। श्रीसूतुवाचो तस्या वचः समाकर्ण्य कारुण्यं नारदो गता। तयोर्बोधनमारेभे कराग्रेण विमर्दयन्। मुखं संयोज्य कर्णान्ते सप्तमुच्चैः समुच्चरन्। ज्ञानप्रबुद्धतां शीघ्रं रे वैराग्यप्रबुद्धता। वेदवेदान्तघोषश्च गीतापाठैर्मुहुर्मुहुः। बोध्यमानो ददातेन कथञ्चिच्छोत्थितो बलात्। नेत्रेरनवलोकन्तौ जम्भ्रन्तौ शालसा भुवौ। भगवत्फलितौ प्रायः शुष्ककाष्ठौ समाङ्गकौ। तुच्छामौ तौ निरीक्षैव पुनः स्वापपरायणौ। ऋषिश्चिन्तापरो जाता किं विधेयं मयेति च। अहो निद्रा कथं याति वृद्धत्वं च महत्तरम्। चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवा भून् मां दृश्यते खिद्यतामिति। विबुद्धमाशफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्मं सुरर्षे त्वं समाचर। तत्ते कर्मा विदास्यन्ते साधवा साधुभूषणाः। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः। भविष्यति क्षणात् भक्ति सर्वतः प्रेसरिष्यति। इत्याकाशवच स्पष्टं तत्सर्वैरभिविश्रुतम्। नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। श्रीनारदवाच अनयाकाशभाण्ड्यापि गोपत्यो निरूपितम्। किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः। वा भविष्यन्ति सन्तस्ते कथम दास्यन्ति साधनम्। यात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषय। श्रीसूतुवाचो तत्तद्भावपि संस्थाप्यो निर्गतो नारदो मुनिः। तीर्थं तीर्थं विनिष्क्रम्य प्रक्षन् मार्गे मुनिस्व।
मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्च निश्चिन्त्यरुच्यते असाध्यं केचन प्रोचुर्जिज्ञेयामिति चापरे मूके भूतास्थान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावः वेदवेदान्तघोषस्य गीता पाठैर्प्रबोधितम् भक्तिज्ञानविरागाणां नो तदृच्छत्रिकं यदा उपायो नापरोऽस्तीति करणे करणे जपं जना योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैर्ह्यमानुषैः एवमर्षिगणैः पृष्टे निर्णयोक्तं दुरासतम् चिन्तातुरस्सोऽथो बदरीवनमागता तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावत्तदर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यरमाभाषा सानुवाचा मुनीश्वमुनिसत्तमा श्रीनारदुवाचो इदानीं भूरिभाग्येन्नो भवद्भिसङ्गमो भवतो कुमारब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन संयुक्ता पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः लीलामृतरसोन्मत्ता कथा मात्रैकजीविनः हरिः शरणमेवं मे नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरा युष्मान्न बाधते येषां भ्रूमङ्गमात्रेणो द्वारपालो हरेः पुरा भूमो निबदतौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेनो दर्शनं भवतामिह अनुग्रहश्च गुरुतभ्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत्किं चाधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रप्रबन्धोषविस्तरम् भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथम् स्थापनं सर्ववर्णेषु प्रेम पूर्वं प्रयत्नतः श्रीकुमारा ऊचुः मां चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायाचुकुशादोत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानां भग्रिणीर्योर्गभास्करः वैचित्रं न मन्तव्यं भक्त्यर्थो मनुवर्तिनी पठते कृष्णदासस्य भक्ते संस्थापना सदा ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः साध्यश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठोत्साधकः पन्थाः सतो विवर्तते तस्योपदिष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्मं तौ निर्दिष्टं व्यमवाचातु यत्पुरा तदुच्यते शृणुस्वाद्य स्थिरचित्ता प्रसन्नधीः द्रव्यज्ञास्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाश्चादेतो कर्म विसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतो बुधैः श्रीमद्भागवतालापा गीता सुखादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् रजस्त्रिदयो कष्टं सुखं भक्तिर्भविष्यति प्रलम्भे गमिष्यन्ति श्रीमद्भागवताध्वने कलेर्दोषाय मे सर्वे जङ्गशब्दात्रिका इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमो रसावहा प्रतिगेहं प्रतिजनं तदा क्रीडां करिष्यति श्रीनारदवाचो वेदवेदान्तघोषश्च गीतापाठिप्रबोधितम् भक्तिज्ञानविरागाणां नो तदृच्छत्रिकं यदा श्रीमद्भागवतालापात् कथितं बोधमेष्यति तत्कदाचोत वेदार्था श्लोके श्लोके पदे पदे छन्दन्तु संशयमहेनं भवन्तं मोघदर्शना विलम्बो नार्थकर्तव्या शरणागतवत्सला श्रीकुमारा ऊचुः वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः आमूलाग्रं रसस्तिष्ठन्नास्तेन स्वाद्यते यथा स भूयः सपृथग्भूता फले विश्वा मनोहरः यथा दुग्धे श्रियं सर्पिर्नास्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा इदं भागवतमनामं पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितम् वेदान्तवेदसुस्नाते गीताय अपि कर्तरि परितापवति प्रयासे मुह्यत्यज्ञानसागरे तदा द्वया पुरा प्रोक्तं सतु श्लोको समर्पितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्रो ते विस्मयमकेनो यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम् श्रीनारदुवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवतो कदवार्दितानाम् समुखगीतकथैकपाना प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदो दयते विवेकः। जय जय श्रीमद्पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये
कुमारन्नारसंवादोनां तुतिवत्सवः श्री बालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओम नमो भगवते वासुदेवाय अथ तृतीयोत्सवः श्री नारदोवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रोक्तोज्ज्वलम् भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः पुत्रकार्यो मया यज्ञः स्थलं तद्वाच्यताम्यह सुखशास्त्रस्य वक्तव्यो वेदपारगैः यत्र श्रीमद्भागवती कथा विधिस्तत्र कर्तव्यो ममेदं पूर्वतामिति श्रीकुमारावूचुः शृण्णारद वक्ष्यामि विनम्राय विवेकिने गङ्गाद्वारसमीपे तु तटमानन्दमानमुखम् नानारसगणिरदुष्टं देवसिद्धन्निसेवितं नानातरुलताकीर्णं नवकोमलबालुकम् रम्यमेकान्तदेशस्थं हिमपद्मसुसौरभम् यत्समीपस्थजीवानां वैरं चेतसि न स्थितम् ज्ञानयज्ञस्त्वया तत्रो कर्तव्यो ह्यः प्रयत्नतः पूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थलं निर्बलं चैवोजराजीर्णकलेबरम् तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्रो भागवती वार्ता तत्रो भक्त्यादिकं व्रजेत् तथा शब्दं समाकर्ण तत्रिकं तरुणायते श्रीसूतवाचो एवं मुक्त्वा कुमारास्ते नारदेनो समं तथा गङ्गातटं समाजग्मो कथा पानाय सत्वरा यदा यातास्तटं ते तु तदा कोलाहलिप्यभूत् लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवत पीयूषो पानाय रसलं पटाः भावन्तोऽप्याययौ सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठ शवनश्च गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथा
निमुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशु सदस्या कथं प्रविष्टा कथमागतेयं मध्ये मुनीना पितर गोविंद स्वरूप करती प्रेमैक धरती भवरोग हंत्री सात्वं चतिष्ठस्व सुधैर्य संश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ता प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिस्तदा निषण्णा हरिदासचित्ते सकल भुवन मध्ये निर्धतास्तेऽपि धन्या निवसति हृदयेषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदिते सा भक्तसूत्रोपनदा ब्रूमोत्ते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संश्रया निगदिते लभते सुभक्ता श्रोतापि कृष्ण समता मलमल्यधर्मयी। जय जय श्रीमद्पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कृष्ण व्रतनमनाम दिवसव श्री बालकृष्ण चरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। श्रीसूतवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिं लौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सला वनमालीकरस्यामपीतवासां मनोभरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डला त्रिभङ्गो ललितश्चारु कौस्तभे विराजितः लावण्यो हरिचन्दनचर्चिता परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः विवेशासु भक्तानां हृदयान्यामलानि च वैकुण्ठवासिनो ये च वैष्णवा बुद्धवादयः कदाचरमणार्थं ते गूढरूपेण संस्थिता तदा ते जयारावो रसपुष्टिर्लौकिकी पूर्णप्रसूनभ्रष्टिश्चाजो शङ्करभो तत्सवासस्थानां च देहके आत्मविस्मृते दृष्ट्वा जातावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरा सप्ताहजन्योद्विलोकितो मया मूढा जटाये पक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो न लोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् गोविन्दस्य करं सवितैव कथा समानं भुवि नास्ति च के के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कलौ कथामयेन लोकहितं विचार्य प्रकाशिता गोपि नवीन मार्ग श्रीकुमारावूचुः हे मानवः पापकृतत्व सर्वदा सदा दुराचाररताभ्यमार्गगाः क्रोधानिदग्धाः कुटिलास्य कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषिकाः स्पृष्टा कुलाश्चाश्रमधर्मवर्जिता येदाम्बिका मत्सरिणोऽपि हिंसका सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्चलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्य पुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वा
वाचा मनसा पिपातकं नित्यं प्रकुर्वन्ति सदा हठेनये परस्वपुष्टामलिना दुराशया सप्ताह यज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनम् यस्य श्रवणमात्रेण पापहानि प्रजायते तुङ्गभद्रातटे पूर्वं भूतमनुत्तमम् यत्र वर्णासु धर्मेण सत्कर्म तत्परा आत्मदेव पुरे तस्मिन् सर्वमेतद्विशारद श्रोतस्मार्तेषु निष्णातो द्वितीय इव भास्कर भिक्षुको वितवान् लोके तत्प्रिया धुन्धुलिस्पृदा स्ववाक्यस्थापिका नित्यं सुन्दरी चुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका सूराजाग्रहकृत्येषु कृपणा गृहः प्रिया एवमनिवस्तो प्रेम्णा दम्पत्यो रममाणयोः कामस्तयोराजन्नासुखाय गृहादिकम् तस्साद्धर्माः समारब्धास्ताभ्यां सन्तान हेतवे वो हिरण्यभाषांसि दीनेभ्यो व्यक्षता सदा धनार्थं धर्ममार्गेणो ताभ्यां नीतं तथा विचा न पुत्रो नापि वा पुत्री ततश्चिन्तातुरोऽभ्युस एकदा साधुजो दुःखात् गृहं त्यक्त्वा वनं गतः अद्या नेत्रचलो जातस्तडागं समुपेयुवान् पीत्वा जलं स्कण्डस्तु प्रजा दुःखेन कर्षितः मुहूर्तादितवे तत्रैव सन्न्यासे कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो जातस्तदन्तिकमो त्वजापादयोस्तस्य निःश्वसन्न्यासंसिता स्फुरा श्रीयतुर्वाचो कथमरोदस विप्रत्वं का ते चिन्ता बलीयसी उदत्तं सत्वरं मह्यं स्वस्वदुःखस्य कारणम् श्रीब्राह्मण उवाच किं भ्रमे विमृशे दुःखं पूर्वपापेन सञ्चितं मदीया पूर्वजास्तोऽयं कवोष्णामुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवाद्विजातयः प्रजा दुःखेन शून्योऽहं प्राणास्त्यक्तो मिहागतः दिग्जीवितं प्रजाहीनं दिग्ग्रहं च प्रजां विना दिग्धनं जानपत्यस्य दिक्कुलं संसतिं विना पाल्यते या मया धेनुः सा वन्द्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि बन्धत्वमाश्रये यत्फलं मद्गृहायातं तच्चं शीघ्रं विनश्यति निर्भागस्यानपत्यस्य किमतो जीवते न हि इत्युक्त्वा सारुरोदोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्या च चित्ते करुणाद्भूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यदि पश्चाद्विप्रमोचे सविस्तरम् श्रीयतिर्वाचो मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं दोषमासाद्यात् च संसारवासना श्रुणविप्रमया तेद्यं प्रारब्धं तु विलोकितम् सप्तजन्मावधि तव पुत्रो नैव च नैव च सन्ततेः सगरो दुःखम् अवापाङ्गपुरत्तथा प्रेमञ्चाद्या कुटुम्बाशं सन्न्यासे सर्वथा श्रीब्राह्मणोवाचो विवेकेनो भवेत् किं मे पुत्रं देहि बलादपि नो ते त्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः पुत्रादेशकहीनोऽयं सन्न्यासस्वस्क एव हि श्रेष्ठाचर्चो लोके पुत्रपौत्रो समन्वितः इति विप्राग्रहं दृष्ट्वा प्राप्तवीतस्सपोधनः चित्रकेतुर्गता कष्टं विधिर्लेखामिव्यार्जनम् नायास्याश्रुतं पुत्रादिधादैव भतोद्यमः ततो हटेन युक्तोऽसि हर्तिना किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं तदा पुत्रो भविष्यति सत्यं शौचमदया दानम् एकभक्तं तु भोजनम् वर्षावधि श्रियाकार्यं तेन पुत्रोऽति निर्मला एवं मुक्ता यो योगी विप्रस्तो गृहमागतः कन्यापाणोबलं दत्त्वा स्वयं यातस्त्व कुत्रचित् तरुणीकुटला तस्य सख्यग्रीचारुरोधः अहो चिन्तामोत्पन्ना फलं चाहं न भक्षये फलभक्षेन गर्भः स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्घाटे व्रजेद्ग्रामे पलायद् गर्भणे कथम् सुखवन्निवसेत् गर्भस्थं कुक्षे कथमुत्सृजेत् तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् यशोदो दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननान्दा सङ्गरेत्तदा सत्यसौजाते नियमो दुराराध्य च दृश्यते लालने पालने दुःखं प्रसूता यस्य वर्तते वन्द्या वा विधवा नारी सुखिनो चेन मे एवं कृतयोगेनो तत्फलं नैव भक्षितम् पत्न्या पृष्टं फलं भुक्तं चेति तदैरितम् एकदा भगिनी तस्याग्रहं स्वीक्ष्या गता तदग्रे कथितं सर्वं चिन्तयेयं मयदेहि मे दुर्बला तेन दुःखेनो ह्यनुजे कर्माणि किम् सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामृसूदितः तावत्कालं स गर्भे भो गुप्ता तिष्ठगृहे सुखम् वित्तं त्वं मत्पतेर्यक्षाचते दास्यति बालकम् आन्मासिको व्रतो बालो इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलम् अर्पयध्वेन्वै त्वं परीक्षार्थं तु साम्प्रतम् तदाचरितं सर्वं तथैव स्त्रीस्वभावतः अधकालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये द्वन्द्वलिं ददौ तया चाकैत्तं भर्ते प्रसूतं सुखमर्भकः लोकस्य सुखमुत्पन्नामात्मदेव प्रयोजयात् ददौ दानं द्विजातिभ्यो जातिकर्मं विधाय च गीतवादित्रघोषो भूत्तद्वारे मङ्गलं वधो भर्तृज्ञे प्रविदवाक्यं स्तन्यं नास्ति कुचे मम पाण्ड्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्थो सुप्रसूताय मृतो बालस्तु वर्तते कामाकार्यगृहे रक्षा सदे भ्रमं बोधिष्यति पदनां तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य
दुन्दुकारीति नाम मात्रा प्रतिष्ठितम् हिमासे निर्गते चाथो साधेनु सुसुभिर्भकम् सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभम् दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमाददे मत्वाश्चर्यं प्रजा सर्वे दिदृक्षा भाग्यो न जातो आत्मदेवस्य पश्यतः तेन्वा बाला प्रसोदस्तो देवरूपीति कौतुकम् न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् यत् कालेन तौ जातो तरणौतनया बुभौ गोकर्णा पण्डितो ज्ञाने दुन्दुकारी महाखला स्नानं शौचक्रियाहीनो दुर्भक्तिक्रोधवर्धितः दुष्परिग्रहकर्ता जासवस्तेन भोजनम् चौरः सर्वजनद्वेषी परमेश्वरप्रदीपकः कारणायार्मकान् धृत्वा तद्या कोपेन पातय हिंसका शस्त्रधारी च दीनान् दानं प्रपीडकः चाण्डालाविरुतो नित्यं पाठहस्ताश्वसङ्गता तेन वेश्या कुसङ्गेनो पित्रं वित्तं तु नाशितम् एकदा पितरो दाढ्या पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो विरोधः बन्धत्वं तु समीचीनं कुपुत्रो दुःखदायका वदिष्ठामि कु गच्छामि को मे दुःखं विपोपहेत् प्राणस्त्यजामि दुःखेन हा कष्टं मम संस्थितः तदानीं तु समागत्यो गोकर्णोज्ञानसंयुतः उदयामास जर्गं वैराग्यं परिदर्शयन् असारः खलु संसारोऽग्रोगभ्यमो भगः तदा कस्यादनं कस्या स्नेहवाञ्जलते निशाम् नाचेन्द्रस्य सुखं किञ्चन सुखं चक्रवर्तिनः सुखमस्तेव रक्तस्य मुनैरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपततिष्ठति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु क्षमाकरणो गन्तुकामः ब्रवीत् किं कर्तव्यं वनेता दत्तं वद सविस्तरम् अन्धकूपे स्नेहपासे बद्धा पङ्गुरुहं सटा कर्मणा वदितो नूनं मामुद्धरदयानिधे श्रीगोकर्णुवाचो देहे सीमांसरुधिरे यभमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च कस्या निजं जगदिदं क्षणभङ्गुनिष्ठं वैराग्यराग्यरसिको भवभक्तिनिष्ठा धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशमुक्त्वा सेवा कथारसमहो नितरां पिबत्वा एवं सुतोक्तिवसतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतिषष्टिवर्षा युक्तो हरेरनुदिनं परिचर्ययासो श्रीकृष्णमापनियतं दशमस्य पाठा जय जय श्रीमद्पुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्याय श्री बालकृष्णो चरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्याय श्री सूतवाचो पितर्युपरते तेनो जननी ताडिता भृजम् वावित्तं तिष्ठति ब्रूहि अनिश्चे लत्तया न चेत् इतद्वाक्य संत्रास्ता सनन्या पुत्रदुःखतः रूपे पादाकुतो रात्रौ तेन सा निधनं गता गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवा धुन्धुकारी गृहे तिष्ठत् पञ्चपण्डितवधूप्रदा अत्युग्रकर्मकर्ता जाततो भूषण तत्पोषण विमूढधीः एकताकुलटास्तास्तु भूषणान्यान् विलिप्सवः तदर्थं निरगतो गेहात् कामान्धो यतस्ततश्च संगृत्यो वित्तं भीष्मं पुनर्गतः यक्षत्सु वस्त्राणि भूषणानि गमन्ति च बहुवित्तो च यमदृष्ट्वा रात्रौ नार्युव्यचारयन् चौर्यं करोत्यजो नित्यामतो राज्या गृहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोर्धागुप्तये गूढामस्माभिः किं न हन्यते निहत्येनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् निश्चयं कृत्वा सुप्तं सम्पद्य रश्मिभिः पाशं कण्ठे निधायास्यो तन्मृत्युमुपचक्रमुः कृतं नाम महाराजो चिन्तायुक्तस्तदा भवान् तप्ताङ्गारसमूहांसो तन्मुखे हि विचिक्षुपुः अग्निज्वालादिदुःखेन व्याकुलो निधनं गता तं देहं मुमुचुरगरति प्रायः साहसिका स्त्रियः अज्ञातं तत्र हस्तं च केनावीतं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोकाभिवर्षिकविकर्षितः स्त्रीणां नैव विश्वासं दुष्टानां कारयेद्बुधा विश्वास्वेयाः स्थितो मूढा सा दुःखैः परिभूयते सुधामयं वचो यासां कामनां रसवर्धनम् हृदयं चुरधाराभं प्रिया को नाम योषिता सङ्गत्तो वित्तं तायाताः उल्टा बहुवर्तिकाः दुन्दुकारी बभूवाता महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धावन्तस्तिशों
स्वन्तरम् शीतातपरिक्लिष्टो निराहारनिवासितः ननेभे शरणं क्वापि हा दैवीतिं मुहुर्वदन् यत्कालेन गोकर्णोऽमृतं लोकादबुध्यत अनाथं तं विदित्वैवो गया श्राद्धम् अचीकरत यस्मिस्तीर्थे तु संयाते तत्र श्रीश्राद्धमर्थ तर्पयन् यस्पत्तीर्थे तु संयाति तत्र श्राद्धम् अवर्तयतो एवं ब्रह्मण स गोकर्णः स्वपुरं समीपैवान् रात्रौ गृहाङ्गणे स्वप्तामागतो लक्षितः परैः तत्र सुप्तं स विज्ञायो धुन्धुकारी शुभान्धवम् निशीते दर्शयामाशा महारौद्रातरं वपुः सकर्णमेषः सकर्धहस्ति सकर्चो महिषो भवत सकृद्वृन्दा च गच्छाग्ने पुनश्चापुरुषो भवत् वैपरीत्यं विदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिका कोऽपि निश्चित्याथ तमब्रवीत् श्रीगोकर्णोवाचो कस्त्वम् उग्रतरो रात्रौ कुतो यातुद्दशामि माम् किं वा प्रेतापिशाचो वा राक्षसोऽसीति सञ्जनः श्रीसूतवाचो एवं पृष्ठदा तेनोरुरोद्धुच्य पुनः पुनः असक्तो वचनोच्चारे संज्ञामात्रं चकारः ततो अञ्जलौ जलं गत्वा गोकर्णस्तदमुदैरयत तत्सेकहतपापोऽसो प्रभक्तमुपचक्रमे श्रीप्रेतुवाचो अहं भ्रात्वा त्वदीयोऽस्मि धुन्धकारीति नामता येनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्यां मे महाज्ञाने विवर्तिनः लोकानां हिंसकासोऽहं स्त्रीभिर्दुःखेन पारितः अतः प्रेतत्वमापन्नो दुर्दशा चापमाम्यहम् वाताहारेण जीवामि दैवाधीना पुलोदयात् अहो बन्धो कृपासिन्धोर्भ्रातरमामस्मोचय कर्णो वचनं श्रुत्वा तस्मै वाक्यमथा ब्रवीत् श्रीगोकर्णवाचो तदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसेमवाश्चर्यमिदं महत् गया श्राद्धान्नमुक्तिश्चेदुपायुज्ञा परास्तिभ किं विधेयं मया प्रेता तत्त्वं वद सविस्तरम् श्रीप्रेतुवाचो गया श्राद्धुस्तेनापि मुक्तिर्मेना भविष्यति उपायामपरं किञ्चित् त्वं विचारय साम्प्रदाम् इत्तद्वाक्यमाकर्णो गोकर्णो विस्मयङ्गतः सदश्राद्धेन मुक्तिश्चेदसाध्यं मोचनं तव इदानीं तु निजमस्थानं मातिष्ठु प्रेतनिर्भयः मुक्तिसाधकं किञ्चित् दाचरिष्ये विचार्य च धुन्धुकारीं निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामाश तां रात्रिं न तदभ्यगा प्रातस्तामकथं दृष्ट्वा लोकः प्रीत्या समागताः सर्वं गतं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्चो ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः साद्रसञ्चया तथा सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परम् गोकर्णास्तं वनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम् तच्छ्रुत्वा दूरता सूर्यास्फुट्स्फुत्यभ्यभासत श्रीमद्भागवतान् मुक्तिसप्ताहं वाचनं कुरु इति सूर्यवचा शौर्ये धर्म्यरूपं विस्तृतम् सर्वे ब्रुवनमयत्तेनो सर्वे ब्रुवन प्रयत्नेनो कर्तव्यं सुकरं तुदम् गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्रो संश्रवणार्थार्दो देशग्रामाञ्जनाययुः वृद्धमन्दाश्चाते तेऽपि पापक्षयाय वै समाजस्थो महान् जातो देवविस्मयकारकः यदैवासनमास्ताय गोकर्णो कथयात् कथाम् सा प्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः ग्रन्थयितं तत्र पश्चात् कीचकमुच्छ्रितम् तन्मूलक्षिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरोपेतं कर्तुमशक्त्या वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्पसः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजो करो दिनान्ते रक्षितागाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत्सशब्दं पश्यतां सदा द्वितीयग्रन्थिवेदनं तृतीयेन्ने तदा सायं तृतीयग्रन्थिवेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनम् स्कन्धा श्रवणात् प्रेततां जहो दिव्यरूपधरो जातस्तुलसीधाममण्डितः पीतवासा गणश्यामा मुकुटे कुण्डलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् तयाहं मोचितो बन्धो कृपया प्रेतकस्मलात् धन्या भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तथा धन्या कृष्णलोको फलप्रदा कम्पन्ते सर्वपापानि सप्ताह श्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति आर्दं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं श्रवणं विदहेत् पापं पापकाशमिधो यथा अस्मिन् वै भारते वर्षे शूरभिर्देव संसदि अकथा श्राविणां पुंसां निष्फलं जन्म कीर्तितं किं मोहतो रक्षितेनोस्पुष्टेन बलीयसा अध्रुवेण शरीरेण सुखशास्त्र कथां विना अस्ति स्तम्भं स्नायुबद्धं मांससोणितलेपितं चर्मावनद्
अपमद्धं दुर्गन्धं पात्रं मूत्रो पुरीशयो जराशोकविपाकार्तं रोगमन्दिरमातुरम् दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कर्मभिडवत्संज्ञान्तं शरीरं मिति वर्णितम् अस्त्रीणातिरं कर्म कुतोऽयं साधयेन्न हि यत्प्रातः संस्कृतमचान्नं सायं तच्चो विनश्यति तदीयरजं पुष्टे काये का नाम नित्यता सप्ताह श्रवणाल्लोके प्राप्ते निकटे हरिः अतो दोषानिवृत्त्यर्थमेतदेव हि साधनम् बुद्बुदा तव दोयेषु मशका इव जन्तुषु जायन्ते मृणायैव कथा श्रवणवर्जिता जलस्य शुष्कवंशस्य यत्र ग्रन्थिविवेदनम् चित्रं किमु तदा चित्राग्रन्थिवेदा कथा श्रवा यद्यन्ते हृदयग्रन्थिश्चिद्यन्ते सर्वसंशया क्षीयन्ते जास्य कर्माणि सप्ताह श्रवणे कृते संसारो कृतमालेपो प्रक्षालनपडीयसि तथा तीर्थे च ते चित्ते मुक्तिरेव बुधै एवं मृदवे तस्मिन् विमानं मा तत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलम् सर्वेषां पश्चिदां भेदे विमानं धन्दुलेषुतः विमाने वैष्णवान् वीक्षा गोकर्णो वाक्यमब्रवीत् श्रीगोकर्णवाचो अत्रैवो बहवः सन्ति श्रोतारो मम निर्मलाः अनेतानि विमानानि न तेषां युगविपत्कृतः श्रवणं समभागेन सर्वेषां हि दृश्यते फलभेदाकुतो जाता प्रप्रबन्धो हरिप्रियाः श्रीहरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तो कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादभिमानद सप्तरात्रां पोस्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्तरजित्ते कृतं भ्रजम् अदृढं चाहतं ज्ञानं प्रमादेन हतं श्रुतं सन्दिग्धो हि यतो मन्त्रो व्यक्तिचित्तो भतो जपः वैष्णवो हतो देशो हता श्राद्धमपात्रकम् हतमसोत्रये दानम् अनाचारं हतं कुलम् विश्वासो गुरुवाक्येषु श्वास्मिन् दीनत्वभावना विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एमादिकृतं चोत्स्यात् तदा वै श्रवणे फलम् पुनस्त्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवं मुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्ण कथा मोचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतः पुनः तदा समाप्तो यज्जातं श्रूयतां तच्च नारदा विमानैः सा संभक्तेषु हृडाभिर्बभूवः जय शब्दानमः शब्दास्तत्रासन भवस्तदा पाञ्चजन्यध्वनिमचक्रे हरसा तत्रं स्वयं हरिः गोकर्णं दोषमालिङ्घ्या करोत्स्व सदृशं हरिः श्रोत्रिण्यान् घनश्यामान् पीतकौशीयवाससः रीरिणा कुण्डिलस्तथा चक्रे हरिक्षणात् तद्ग्रामे स्ताज्जीवा आश्वाश्चाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरलोके ते यत्रो गच्छन्ति योगिनः गोकर्णेन गोपालो गोलोकं गोपवल्लभः तथा श्रवणतः प्रीतो निर्यो भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गता अयोध्यावासिनः पूर्वं यथा रामेण सङ्गता तथा कृष्णेन तेनेदा गोलोकं योगि दुर्लभः यत्त सूर्यस्य सोमस्य सिद्धानां नागतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवताश्रवा ब्रूमोत्तते किं फलमृद्धमुज्ज्वलम् सप्ताहयज्ञे न कथासु सञ्चितम् करुणेन गोकर्णकथाक्षरो ये पीताश्च ते गर्भगता न भूया वाताम्बुपर्णा शनदेहशोषणे स्तपोभिरुग्रे चिरकालसञ्चितै योगैश्च संया तिनतां गतिं वै सप्ताहगाथा श्रवणेन यान्ति या इतिहासोऽमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थ ब्रह्मानन्द परिप्लुतः आख्यानमेतत् परमं पवित्रम् श्रुतं सकृद्वै विदहेत गौघम् श्राद्धे प्रयुक्तं पितृतृप्तिमावहे नित्यं सुपाठाद पुनर्भवं च जय जय श्रीपतिपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये गोकर्णमोक्षमणमणां पञ्चमोत्सवः श्रीबालकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय अथ षष्ठोऽध्याय श्रीकुमारावोचु
अस्ते सम्प्रपक्ष्यामः सप्ताहो श्रवणे विधिम् सहयैर्वसुभिश्चैव प्रायासाद्विधिस्मृतः दैवज्ञं तु समाहूयो मुहूर्तं प्रक्षेयस्मृतः विवाहे यादृशं वित्तं तादृशं परिकल्पये नभस्सो आश्वनोर्जौ च मार्गश्रीसस्सुचरणभाः इति मासाकदारम्भे श्रोत्रीणां मोक्षसूचकाः मासानां विप्रहेयानि त्यानि त्याज्यानि सर्वथा सहायाश्चेत्तरे तत्र कर्तव्यासोद्यमाश्च ये हरि ओं देशे देशे यथास्येयं वार्ता वेश्या प्रयत्नतः भविष्यति कदा यात्रा आगन्तव्यं कुटुम्बिभिः दूरे हरिकथाः केचित् दूरे चाच्युतकीर्तनाः क्रियासूत्रादयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ताये वैष्णवाः कीर्तनोत्सुकाः देशेव पत्रं प्रेष्यं च तल्लेखानमितेरितम् तेष्वेवं पत्रवेश्यं च तल्लेखनमितेरिदम् सतां समाजो भविता सप्तरात्रं सुदुर्लभम् अपूर्वरसरूपैवोतकां कथा चात्तं भविष्यति भागवत्पीयूषपानायोलम्पटा श्रीभागवत्पीयूषोपानायो रसलम्पटाः तश्च तथा शीघ्रमायाता प्रेम तत्परा नावकाशो कदाचिच्चिन्दिनमात्रं कथापितो सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभम् एवं माकरणं तेषां कर्तव्यं वनेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतम् विशालावसुधादित्र कर्तव्यं तत्कथास्थलम् शोधनं मार्दनं भूमिर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहे कोणे निवेशयेत् अरवाक् पञ्चाहतो यत्नास्तीर्णानि प्रमेलयेत् कर्तव्यमण्डपाप्रोक्तै कदलीखण्डमण्डितः फलपुस्त्रैतर्लेभिस्वपितानेन विराजितः दिक्षोरुजारोपै बहु सम्पद्विचारय ऊर्ध्वं सप्तैव लोकास्सु कल्पनीया सविस्तरम् तेषविप्रावृक्तश्च स्थापनीया प्रमुद्य च पूर्वं तेषां मासानै कर्तव्यानि यथोत्तरम् चापि तथा दिव्यामासनं परिकल्पयेत् उदङ्मुखो भवेद वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेद्भवेद् वक्ता श्रोता चोदङ्मुखस्तदा अथवा पूर्वदिज्ञेया पूज्यगमध्यतः श्रोत्रेणामागमे प्रोक्ता देशकालादिको विदैः विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृतो दृष्टान्तकुशलो धीरो वक्ता कार्योत निःस्पृहा हरिः ओम् अनेक धर्म विभ्रान्तो स्त्रीणां पाखण्डवादिनां सुखशास्त्रकथाचारे त्यक्तास्ते त्याज्यास्ते यदि पंडिताः भक्तुः पार्श्वे सायार्थो अन्यः स्थाप्य सदा विधा पंडिता संशयक्षेता लोकबोधन तत्परः भक्ताक्षौरं प्रकर्तव्यं दिनादर्वाक् प्रदाप्तये अरुणोदयेशो निर्वृत्य शौचं स्नानं समाचरेत् हरिः ओम् नित्यं सञ्चेपतः कृत्वा सन्ध्यायाद्यत्स्वयत्प्रत्नतः विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् सन्तप्त विशुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तदा कष्टम् उद्दिश्य मन्त्रेण चरितपूजाविधिं क्रमात् दक्षिणा नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मगनं दीनं मां करुणानिधे करं मोहं गृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवतास्यापि ततः पूजा प्रयत्नतः कर्तव्या वेदना प्रीत्या धूपदीप समन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् श्री प्रसन्न चित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताक्षोऽयं प्रत्यक्षाकृष्ट एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य भक्तारं चाथ पूजयेत् सम्भोस्य वस्त्रपूजाभिः पूजान्ते तं च संस्तवेत् सुखरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथा शक्त्या धारणीया सैवै वर्णं पञ्च विप्राणां कथाभङ्गो निवृत्तये कर्तव्यं तैर्हरिर्जाप्यं तादृशाक्षरविद्यया ब्राह्मणान् वैष्णवाश्चान्यास्ता कीर्तनकारिणः दत्व्यासं दत्ताज्ञः स्वयमासनमाविशे लोकवित्तुद्धनागारो पुत्रचिन्तां विदुष्य च कदाचित्ता शुद्धमती स लभेत् फलमुत्तमम् आसूर्योदयमारभ्यो
कर्तव्यो मध्याह्ने घटिकाद्वयम् तद्गदा मनो कार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रोदयार्थं मे लब्ध्वा रस्सुकावः भविष्यान्नेन कर्तव्यो एकवारं कृतार्थिना उपोत्सो सप्तरात्रं वै शक्तिश्चेच्छा शृणुयत्तदा कृतपानं पयापानं कृत्वा वै शृणुयात् सुखम् हरिं घृतं पानपयप्पानो कृत्वा शृणुयात् सुखम् फलः फलाहारेण वा भाव्यामेकभुक्तेन वा पुनः सुखसाद्रं भवेत्यद्दु कर्तव्यश्रवणाय ततो भोजनं तो परं मन्ये कथा श्रवणकारण नोपवासो परप्रोक्तः कथा विग्धिकरो यदि सप्ताहव्रतनां पुंसां नियमां शृणु नारद इष्टदीक्षाविहीनानां नाधिकारः कथास्रवे ब्रह्मचर्यमदाचोक्ते पत्रावल्यां च भोजन कथा समाप्तो भुक्तिमजा कुर्या नित्यं कथाप्रति जलं मधुतैलं च गरिष्ठानं तथैव च भावदुष्टं पर्युषं जिहा नित्यं कथाप्रति कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेत्यो कथाप्रति वेदवैष्णवविप्राणां गुरुगोप्रतिनां तथा स्त्रीराजमहितां निन्दां वर्जयत् कथाप्रति रजस्वलान्त्यजम्लेक्षापतितभ्रात्यसैकैस्तथा द्विज द्विज वेदबाह्यश्चो नावतिध्यत् कथाप्रति सत्यं शौचं दयां मौना मार्जवं विनयं तथा उदारो मानसं तदवदेवं कुर्यात् कथाप्रति दरिद्रश्च क्षयीरोगी निर्भाग्या पापकर्मवान् अनपत्यो मोक्षकामा शृणुयाच्चो कथामिमाम् पुष्पागागबन्ध्या च बन्ध्यायाच्च मृतार्पका स्रवतगर्भा च या नारी तया श्राव्या प्रयत्ततः एतेषु विदनाश्रावे तदक्षयतरं भवेत् अत्युत्तमात् खादिभ्यं कोटियज्ञफलप्रदा एवं वृत्ता व्रतविधे मुद्यापनावताचरेत् जन्माष्टमी व्रतमिमं कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नद्यापनागृह श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाहि यज्ञेऽस्मिन् समाप्ते स्तोत्रभिस्तदा पुस्तकस्य चाक्भक्तश्चो पूजा कार्यातिभक्तितः प्रसाद तुलसीमाला श्रोत्रभ्यश्चादीयताम् मृदङ्गो ताललतं कर्तव्यं कीर्तनं ततः जय शब्दं नमः शब्दं शङ्खशब्दं चकारयेत् हरिः ओम् विप्रेभ्यः याचकेभ्यश्च वित्तम् अन्नं च दीयताम् विरक्तश्चेत् भवेत् श्रोता गीता वाचा परिहने गृहस्थश्चेत् दाहोमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं जजुह्यात् विधिनादशमस्य च पायसं मधुमरविसर्मिश्च तिलान्नादिकसंयुतमो अथवा हवनं कुर्यात् गायत्राजुर्माहितः तन्मयात् तत्पुराणस्य परमस्य च तत्पदः होमाशक्तो बुधो हौम्यं दद्यात् तत्फलसिद्धये नानाचिद्दिनोदार्थं न्यूनताधिकतानयोः दोषयो वृषमार्थं च पठेन्नाम सहस्रकम् येनु स्यात् सफलमसरभं नास्ति तात्मादिकं यतः द्वादश ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः सुपर्णं धेनुं च व्रतपूर्णभेतवे शक्तौ फलत्रयमिदं स्वर्णसिंहः समविधाय च तत्रास्यो पुस्तकमस्ताप्यं लिखितं ललिताक्षरम् सम्पूज्य वाहनाद्यैस्तदुपचारे च दक्षिणा वस्त्रभूषणगन्धाद्यै पूजितायो यतात्मने आचार्याय सुधीर्दत्ता मुक्ता स्याद्भवबन्धनैः एवं कृते विधाने च सरपापं निवारणे फलदं स्यात् पुराणं तो श्रीमद्भागवतं शुभम् धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयो श्रीकुमारा ऊचुः इत्येकैतं सर्वं किं भूय श्रोतुमिच्छसि श्रीमद्भागवतेनैव भक्तमुक्तिकरे स्थिते श्रीसूतवाचो इत्युक्त्वा ते महात्मानः प्रोचुर्भागवती कथां सर्वपापहरां पुण्यां भक्तिमुक्तिप्रदायिनां शृणुतां सर्वभूतानां सप्ताहं निवतात्मनां यथा विदितो देवं तुष्टभो पुरुषोत्तमः तदन्ते ज्ञानवैराग्यं भक्तीनां पृष्ठपरा कारुण्यं परमं च भूत् सर्वभूता मनोहर नारदस्यो कथार्थो भूत्सिद्धे स्वयं मनोरथे पुलकीकृत सर्वाङ्गां परमानन्दसंवृतः एवं कथां समाकरणं नारदो भगवत्प्रियः प्रेमगदगदया वाचा तानुवाचा कृताञ्जलिः श्रीनारदवाचो धन्येऽस्मिनुगृहीतोऽस्मि भवद्भिः करुणापरैः मे भगवान् लब्धा सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यदा कृष्णः श्रवणाद्यस्य लभ्यते श्रीसूतवाचो एवं ब्रवीत तत्तो नारदे वैष्णवोत्तमे हरिब्रह्मसमागायातः सुखो योगेश्वरस्तदा तत्राजयो षोडशवार्षिकस्ता व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा तथा वदानेन जलाभपूर्णा प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा च तस्या परमोरुदेशं सद्यः समुत्थाय ददुर्महासनम् प्रीत्या सुरर्भिस्तमपूजयत् सुखं स्थितोऽवदत्सन् शृणुतामलाङ्गिरम् श्रीसुकुवाच निगम कल्पतरोर्गलितं फलम् सुखमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुका धर्मः प्रोज्झित कैत्रवोऽत्र परमो निर्मत्सराणां सताम्
वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरा सद्योरेद्यवरुध्यते त्रिकृतभिः शुश्रूषुभिस्तक्षणात्। श्रीमद्भागवतं पुराणतिलकं यद् वैष्णवानां धनं यस्मिन् पारमहंसमेव ममलं ज्ञानं परं गीयते। यत्र ज्ञानविरागभक्तिसहितं नैष्कर्ममावेष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमोचे नराः। स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अदाभिबन्धु सद्भाग्या मामञ्चत करिष्ये। श्रीसूतवाच एवं ब्रुवाणे सत्बादरायणौ मध्ये सभायां हरिराविरासे। प्रह्लाद बल्यो धव फाल्गुनादिभिः वृतासुरर्षे स्तम पूजयच्च तान्। दृष्ट्वा प्रसन्नं महदासने हरिं चैचक्रे की तन्मधृतस्तदा। भवो भवान्या कमलासनस्तो तत्रागमत्के तनदर्शनाय। प्रह्लादस्तालधारी तरलगतितया चोद्धवः कांस्यधारी बीडाधारी सुरर्षि स्वरकुशलतया रागकर्ता जुनो भू। इन्द्रो वादीन् मृदङ्गां जय जय सुकरा कीर्तने ते कुमारा। यत्राग्रे भावभक्ता सरसरचनया व्यासपुत्रो बभूव। ननर्तमध्ये त्रिकमेव तत्रो भक्त्यादिकानां नटवत्सु तेजसाम्। अलौकिकं कीर्तनमेतदीक्ष्य हरे प्रसन्नोऽपि वचो ब्रवीत्। मत्तो परं भावव्रतात् दृढोद्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतम्। सत्त्वेति तद्वाक्यमतिप्रसन्ना प्रेमार्धचित्ता हरिमुचिरेते। नगाः गाथासु च सर्वभक्ते रेभिस्त्वया भाव्यमिति प्रयत्नात्। मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युतः। ततो नमत्तुच्चरणेषु नारदो तथा सुकादीन पितापुसांश्च। अथ प्रहृष्टा परिनष्टमोहा सर्वे ययुः प्रीतकथामृतास्ते। भक्तिः सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा सुखेन। अतो हरेर्भागवतस्य सेवनात् चित्तं समायाति हि वैष्णवानां। दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां। संसारसिन्धो परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। श्रीशौनकवाचो सुखेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः। सुरर्षै कदा ब्रह्मैश्चिन्दिं मे संशयं तु माम्। श्रीसूतवाचो आकृष्टो निर्गमात्रिशद्वर्षाधिकतकलौ। नवमीतो नभस्ते च कथा रम्मं सुखो करो। परीक्षणान्ते च कलौ वर्षो सततये। शुद्धे शुचौ नवम्यां च धेनुजो कथयत्कथा। तस्मादपि कलौ प्राप्ते सद्वर्षतकृते सति। गोचरोर्जे चिरे पक्षे नवम्यां ब्रह्मणः स्तुताः। इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ। हलो भागवती वार्ता भवरोगविनाशिनी। पृष्ठप्रियमसकलकल्मषनाशनं च मुक्तेक हेतुमिह भक्तिविलासकारी। सन्ता कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलन सेवया किम्। स्वपुरुषमपि वेक्ष्यपाशहस्तं वदति यमः किल तस्य कर्णमूले। परिहर भगवत्कथा सुमत्तान् प्रभुरः मन्यनृणां न वैष्णवानाम्। असारे संसारे
विष संगा कुलधिया क्षणार्धं क्षेमार्थं पिबत सुखगाथा तुलसुधा किमर्थं व्यर्थं वो व्रजत कुपथे कोत्सित कथे परीक्षे साक्षिया श्रवणगत मोक्त्यो ते कथने रसप्रवाह संस्थेन श्रीसुके निरिता कथा कंठे सम्पद्यते येन स वैकुण्ठपुरुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथा तो निर्मलं नास्ति किञ्चित् पिब परसुख हेतोर्द्वादशस्कन्धसारम् एतां यो निततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यथार्थ्यान्न हि भुवनये किमप्यसाध्यम् जय जय श्रीमद्पुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्यं श्रवण विधिकथं नाम षष्ठोत्सव श्री बालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय श्रीमद्भागवतपुराणम् जन्माद्यस्य यतोऽन्वयादितरतः सार्थेष्वेज्ञः स्वराट् तेने ब्रह्महृदाययादिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्मः प्रोजितकैत्रवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वरः सद्यो हृद्यवरोध्यतेऽत्र कृतवी शुश्रूषुभिस्तक्षणात् निगम कल्पतरोर्गलितं फलं सुखमुखादमृतद्रव संयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः नैमिषे निवसच्छेत्रे ऋषयः सौनकादयः सत्रं स्वर्गाय लोकाय सहस्रमयो सर्वमासत ता एकदा तु मुनयः प्रातुर्हुतहुताग्नयः संकृतं शोधमासेन पप्रक्षोरितमादरा श्रीऋषयः ऊचुः त्वया खलु पुराणानि शेतिहासानि च नघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः श्रोता परावरविदो विदुः वेद त्वं सौम्य तत्सर्वं तत्त्वं सस्तनुग्रहात् ब्रूः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्ताञ्जसायुष्मन् भवता यद्विनिश्चितम् पुंसामेकान्तता श्रेयस्तन्ना संसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः दासोधोत्र यत्सारं समुद्धृत्य मनीषय ब्रूहिणा श्रुतधानाम् येनात्वा सम्प्रसीदति सूतजानासि भद्रं ते भगवान् शाश्वतां पतिः देवक्यां वसुदेवस्य
देवस्य जातो यस्य च कीर्षया तन्नाशुश्रूषमाणानामहर्षाङ्गानुवर्णितुम् यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्ना संसृतिं घोरां यन्नामा विवशो गृह्णन् ततः सद्यो विमुच्येतो यद्विभेति स्वयं भयम् यत्पादसंश्रयाशोता मुनया पुरुषमायनाः सद्यः पुनन्तु वसुश्चाः सुदृण्यान्योपनुसेवया को वा भागवतस्तस्य पुण्यश्लोकेऽन्यकर्मणः शुद्धिकामो न शृणुयाद्यशः कलिमलापहम् तस्य कर्माण्युदाराणि परगीतानि सूरिभिः ब्रूहि न श्रद्धानानां लीलया दधः कलाः अथाख्यायिः हरेर्धीमान्नवतार कथा शुभाः लीलाविहतस्वैरोमीश्वरस्यात्ममायया वयं तु नावृतृप्यामा उत्तमसलोकविक्रमे यच्छन्वतारसज्ञानां स्वादु स्वादु पदे पदे कृतवान् अखिलवीर्याणि सह रामेण केशवः अतिवर्त्यानि भगवानो गूढः कपटमानुषः कलिमर्त्या कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनां दीर्घचित्रेणो कथायां शिक्षणा हरेः त्वं न सन्दर्शितो धात्रा दुस्तरं निस्थितिर्षता कलिमसत्तो भरं पुंसां कर्णधारो युवार्णवम् ब्रूहि योगेश्वरै कृष्णे ब्रह्मण्ये धर्मवर्मणे स्वां काष्ठा मधुनोपेते धर्मः कं शरणं गतः जय जय श्रीमद्भागवते महापुराणे पारमश्यां संहितायां प्रथमस्कन्धे निमिषवाख्याने प्रथमोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओम नमो भगवते वासुदेवाय अद्वितीयाध्याय श्री व्यासुवाच इति सम्प्रश्न संघ्रष्टो विप्राणां रौमहर्षणे प्रतिपूज्यावजस्तेषां प्रवक्तमुपचक्रमे श्रीसूतवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुभाव पुत्रेति तन्मयतया तरवोऽभिनेदुस् तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतिथिते शतमां तमोन्दम् संसारिणां करुणायाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्यो नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरये मुनयः साधु पृष्टोऽहं भवद्भिर्लोकमङ्गलम् यत्कृताग्निसम्पन्नो येनात्माशु प्रसीदति स वै पुंसां परो धर्मो यतो भक्तिरथोक्षजे अहेतुक्या प्रतिहता ययात्माशं प्रसीदति वासुदेवे भगवते भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं चायदहैतुकम् धर्मस्वनुष्ठितः पुंसां विश्वक्सेनो कथासुया उत्पादेद्यतिरतिं श्रम एव हि केवलम् धर्मस्याह्यापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मेकान्तस्य कामो लाभाय हि स्मृतः कामस्योनेन्द्रियप्रेतृल्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यस्यैह कर्मभिः वदन्ति तत्त्वतद्विदस्तत्त्वं यज्ज्ञानो मतद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्दते श्रद्धानां मुनयो ज्ञानो वैराग्ययुक्तयाः पश्यन्त्यात्मानं मुनयो ज्ञानो वैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अतः पुंभृद्विश्रेष्ठा वर्णाश्रम विभागशः वनिदिष्टस्य धर्मस्य संसिद्धिर्हरितोषणा तस्मादेकेन मनसा भगवान् हंसा त्वतां पदिः श्रोतभ्याकृतभ्यश्च देया पूज्यश्च नित्यदा यदनुध्यासनायुक्ताः कर्मग्रन्थिनिबन्धनम् निकोपिदास्तस्य को न कुर्यात् कथारतिम् शुश्रूषो श्रद्धानस्योपासुदेवः कथारुचिः स्यान्महत्सेवया विप्रा पुण्यतीर्थानि शृणुतां सुखतां दृष्टो पुण्यश्रवणकीर्तनः यद्यन्तस्तो हि भद्राणि विदुनोति नष्टप्रायो सुभद्रेषु नित्यं भागवत सेवया भगवत्युत्तमसलोके भक्तिर्भवति नैष्टिकी तदा रजस्तमो भावा कामलोभादयस्य एतैरनाविद्धं स्थितं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियो गतः भगवत्तत्त्वविज्ञानमुक्तसङ्गस्य जायते यद्यन्ते हृदयग्रन्थि छिन्दन्ते सर्वसंशया क्षीयन्ते चास्य कर्माणि दृष्टा एवात्मनीश्वरे अतो वै कवयो नित्यं भक्तिपरमया
परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मा प्रसादने सत्त्वं रजस्तम इति प्रकृतिर्गुणास्ते युक्त परपुरुष एवासधत्ते इत्यादये हरिभिरिञ्च हरेति संज्ञा श्रेयांसि तत्र खलु सत्त्वनरोणां स्युः पार्थिवाद्दारणो धूमस्तस्मादग्निश्रयीमयः तमसस्तोरजस्तस्मास्तत्त्वं यद्ब्रह्मदर्शना हेजरे मुनियोथाग्रे भगवन्तं मधोक्षजम् तत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनुतानिह मोक्षवो घोररूपान् हित्वा भूतपतिनतो नारायणकलाशान्ता भजन्ति यनसूयवा रजस्तमः प्रकृतयः समशीला भजन्ति वै भूतप्रजेशातेन श्रियेश्वर्या प्रजेप्सवः वासुदेवो परा वेदा वासुदेवो परामखाः वासुदेव परायोगा वासुदेव पराः क्रियाः वासुदेव परम ज्ञानं वासुदेवो परं तपः वासुदेव परो धर्मो वासुदेव परागतिः स एवेदं ससर्जाग्रे भगवान् आत्ममाजयाम् शद्रूपया च सौ गुणमय्या गुणो विभुः तया विलसते स्वेषु गुणेषु गुणमानुषु अन्तः प्रविष्ट आभाते विज्ञानेन प्रजृम्भितः यथा वर्णितो वह्निन्दारुसेक्यं त्रयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावै भूतसुखेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भुङ्क्ते भूतेषु तद्गुणान् भावत्तेषु सत्त्वेनो लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यं नरादिशो जय जय श्रीमद्भागवते महापुराणे पारमश्यां संहितायां प्रथमस्कन्धे निमिषोपाख्याने द्वितीयवत्सवः श्रीबालकृष्णोचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओं नमो भगवते वासुदेवाय अथ तृतीयवत्सवः श्रीसूतवाचो जगृहे पौरुषमरूपं भगवान् महदादिभिः सम्भूतं कोड्स्कुलमादौ लोकशिक्षया यस्याम्बस्यानस्यो योगवृद्धां पितनवता नाभिर्दाम्बुजादासीत् ब्रह्मा विश्वसृजाम्पति यस्या वयस्स्थानैः कल्पितो लोकविस्तरः तत्त्वै भगवतो रूपं विशुद्धं पश्चिन्नतो रूपमदभ्यचक्षा सहस्रपादो रुभुजानमाद्भुतमो सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यं वरकुण्डलोल्लस एतन्नानावताराणां निधानं बीजमव्ययम् यस्याञ्जांसेन सृज्यन्ते देवतिर्यं नरादयः स एवं प्रथमं दैवः कौमारं सर्गमास्थितः दुश्चरं ब्रह्मा ब्रह्मचर्यामखण्डितम् द्वितीयं तु भवायास्यो रसात् तलगतां महीम् उत्तरिश्चन्नुपादत्त यज्ञे जाजौकरं तृतीयो मृत्सर्गं च देवर्षित्वमुतेवसाम् तन्त्रं चातुतमाचष्टा नैष्कर्मं कर्मणां गते तृतीये धर्मकलासर्गे नरनारायणाभृषि भूत्वा त्वमोपशमोपेतां करोद्दुश्चरं तपः पञ्चमाकपिलो नाम सिद्धे सक्कालविप्लुतमो प्रोवाच सुभये साङ्ख्यं तत्त्वग्रामाभिनिर्णयम् षष्ठे अत्येरपत्यत्वं व्रतः प्राप्तोऽनुसूययाम् अन्वेक्षे केमलर्कार्या प्रह्लादादिभ्य ऊचिवा ततः सप्तम आकूत्या रुचिर्यज्ञो जायतो सयामाद्यै सुरेखणे पात्रायं भवान्तरम् अष्टमे मेरुदेव्यां तु नाभिर्जातो उरुक्रमः दक्षिणपद्मधीराणां सर्वाश्रमनमस्कृतम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं बभुः दुग्धे मा मोचवधेर्विप्रास्तेनायं स उसत्तम रूपं सा जगृहे माच्यं चाक्षोदधि सम्प्लवे आभ्यारोप्य महीमय्यामपाद्वैवस्वतं मनो सुरासुराणां हृदयमथनां मन्दराचलमो तत्रे कमलरूपेण पृष्ठ एकादशे विभो धान्वन्तरं द्वादशमं त्रयोदशमेव च अपायत्सुरानान्यान् मोहिन्या मोहयन् श्रिया चतुर्दश नारसिंहं बिभ्रद्दैत्येन्द्रियमूर्जितमो दाराकर्जेर्वक्षस्येरेकां कट्यकृत्यथ पञ्चदशं वामनकं घृत्वा गादाध्वरं बलेः तत्रयं याजमाना प्रत्यद्यत्यस्त्रो त्रिविष्टपाम् अवतारे षोडशमे पश्यन् ब्रह्मध्रुवो नृपान् त्रिसप्तकृत्वा कपितो निक्षत्रामकरोन्महि ततः सप्तोदशे जातः सत्यवत्यां पराशरात् तत्रैवेदतरोशाका दृष्ट्वा पुंसोऽल्पमेधसा नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रानिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिने विष्णुः प्राप्य जन्मनि रामकृष्णापि भुवो भगवान् हरध्वरम् ततः कलौ प्रभमृद्धे सम्मोहाये सुरत्पिशाम् शुद्धो नाम्ना जनसुतः कीकटेशो भविष्यति अथासौ युगसन्ध्यायां दस्युप्रायेषु राजसु जनता विष्णुयशुसो नाम्ना कल्किर्जगत्पतिः अवतारा शङ्केया हरेः सत्त्वन्निधिर्द्विजाः विदासिना कुल्या सरसा शिवसहस्रशः विषयो मनवो देवा मनवुत्ता महौजसः सर्वे हरेरेव प्रजापतयस्तथा एते चांस कला पुंसा कृष्णस्तु भगवान् स्वयम् इन्द्रादिभ्यः कुलं लोकं प्रणयन्ति युगे युगे जन्मगुह्यं भगवतो या एतत्प्रेतो नरः
सर्वतः सायं प्रातः गणन् भक्त्या दुःखग्रामाद् विमुच्यते एतद्रूपं भगवतो हि रूपस्योचितात्मनः मायागुणैर्विरचितं महदा देवीरात्मने यथा नवसमयो मेघौघो नेडुर्वा पार्थिवो निले एवं दृष्टरिद्रश्चद्वामरोपितमबुद्धिभिः अतः परं यदव्यक्तो मभ्यूढगुणविभृतम् अदृष्टाच्युतवस्तुत्वात् सजीवो यत्पुनर्भव यत्रेमे सततरूपे प्रसिद्धित्य स्वसंविदा अविद्यात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्देशो परता देवी माया वैचारदीमति सम्पन्न एवेति विदुर्महिम्ने स्वे महीयते एवं जन्मानि कर्माणि कर्तुर्धनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पदे सा वा इदं विश्वममोघलीला सृजत्यवत्यत्र संजतेऽस्मिन् भूतेषु चान्तर्हितयात् स्वतन्त्र काड्वार्गिकं जिघ्रति च गुणेश न चास्य कश्चिन्नृपणेन धातुर्रवैत चन्तुः कुमनीश भूति नामानि रूपाणि मनोचोभिस्तन्तन्वन्तो सन्तन्वतो न नरचर्यामि सा वेद धातुपदिं परस्यो दुरन्त वीर्यश्रद्धाङ्गपाणे व्योमाया सन्ततयानुवृत्त्या भजेत तत्पाद सरोजगन्धम् अतेह धन्या भगवन्त इत्थं यद्वासुदेवे लोकनाथे कुर्वन्ति तत्र सर्वात्मकन्वामात्मभावं येन यत्र भूया परिवर्तवग्राव इदं भागवतमनामो पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषि निःश्रेषाय लोकस्य धन्यं स्वस्तेनं महत् तदिदं ग्राह्यामाशा श्रुतमात्मावताम्बरम् सर्वेदितिहासानां सारं सारं समुद्धृतम् चतुसंस्रावयामाशा महाराजं परीक्षितम् प्रायोपविष्टं गङ्गायां परितं परमर्षभिः कृष्णे सुधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टतृषामेव पुनारार्कोध्वनोदितः तत्र कीर्तयतो विप्रर्षेर्भूरितेजसा अहं चात्यगमं तत्र निविष्टस्तदनुग्रहात् श्रावयिष्यामि यथाधीतं यथामति जय जय श्रीमद्भागवते महापुराणे पारमंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने तृतीयोत्सवः श्रीबालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ॐ नमो भगवते वासुदेवाय अथ चतुर्थोत्सवः श्रीव्यास उवाच इति ब्रह्माणं संस्तोयो मुनीनां दीर्घसत्राणां वृद्धा कुलपति सूत बृहवः व्रज सौनको ब्रवीत् श्रीसौनकुवाचो सूत सूत महाभागो वदनो वदताम्बरः तां भागवतीं पुण्यं यदाह भगवान् सुखः कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना तदा संचोदिता कृष्ण कृतवान् संहितां मुनिः तस्य पुत्रो महायोगी समद्रङ्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढ इवेयते दृष्ट्यानुयान्तं सिमात्मजप्यलग्नं देव्यो भूयापरितधुर्नतु सस्यचित्रम् तदिवीक्ष्य प्रक्षति मनो जगतस्तवास्ते स्त्रीपुंभिदानतु सुतस्य विविक्तदृष्टि कथं मा लक्षितः पौरै सम्प्राप्तः कुरुजाङ्गलान् जडवद्विचरन् गजसाहवये कथं वा पाण्डवेयस्यो राजरसेवनुना सह संवादातं भूत्ताता यत्रैषात्मते श्रुते सा गोतो वनमात्रं हि गृहेषु गृहमेधिनाम् वीक्षते महाभागस्तीर्थे कुर्वस्तदाश्रमम् अभिमन्युश्रुतमसूतो प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः सा सम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गायामनाधृत्यादिराश्रयाम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः तं सवीराश्रियमङ्गदुस्तजां ये वै सतोस्त्रेष्टुमहो सहस्वी शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्दिनात्मार्थमसौ पुराश्रयं मोच निर्विद्य कुतः कलेवरम् तत्सर्वं नासमाचक्षो पृष्टो यदि हि किञ्चन मन्येतां विषये वाचां स्नाता मन्यत्र छन्दसा श्रीसूतवाचो द्वापरे समनप्राप्ते तृतीये युगपर्यये जातापराशराद्योगी वासभ्यां कलया हरे सा कदाचित् सरस्वत्या उपस्पृश्यो जलं शुचिः विविक्तदेशे आसीना उदितेरभिमण्डले परावर्ग्यः सारसिः कालेनाव्यक्तरङ्घजा युगधर्मापतिकरां प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिर्ध्यासं च तत्कृतम् आसम् अश्रद्धदानान्यसत्त्वान् दुर्मेधान् हसताजुषः दुर्भगांश्चो जनानवीक्ष्य मुनिर्दिग्वेन चक्षुषा सर्ववर्णाश्रमाणां यद्यद्यो हितमदमोघद्रिक हरि ओं चातुर्होत्रं कर्मशुद्धं प्रजानां वीक्ष्य वैदिकम् वेदधाद्यज्ञ सन्तप्त्यै वेदमेकं चतुर्विधाम् दिग्धिजो सामाथवाक्यां वेदाश्चत्वारो तद्भृताः इतिहासपुराणं च पञ्चमो वेद उच्यते
तत्तग्वेदरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुतः अथर्वाङ्गिरसात् सामेत् सन्तुर्धारणो मुनिः इतिहास पुराणानां पितामहेनो महर्षणा इत्ता एतऋषयो वेदं स्वं स्वं व्यस्यन्यनेकधा शिष्यैः प्रशिष्यैः तच्छिष्यैर्वेदास्ते साखिनो भवान् त एव वेदा दुर्वेदिर्धायन्ते पुरुषर्यथा एवं चकार भगवान् व्यासाकृपणवत्सला स्त्री शूद्रबन्धूनां स्त्रीणा श्रुतिगोचराः कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मेकेनापीथा नातुश्चहृदयं ततः प्रसीददाधृत्यः सरस्वत्यास्तटे शुचौ वितर्कयन् विभक्तश्च इदं प्रोवाच्य धर्मवित् प्रतेन हि मया चन्दांसि गुरुवोक्तयः मानता निर्विलेकेन गृहीतं चानुशासनम् भारतव्यापदेशेनायाम्नायार्थ्यश्चतर्थितः दृश्यते यत् धर्मादि स्त्री शूद्रादिभिर्प्सुता तथापि पदमेदोः यात्मा चैवात्मना विभोः असम्पन्नम् इवाभाति ब्रह्मप्रचस्व सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियः परमहंसानां ता एवो हि प्रियाः तस्यैवं किलमात्मानं मन्यमानस्य खिद्यता पृष्ठस्सो नारदोऽभ्यागात् आश्रमज्रप्रागुदाहृतम् तमभिज्ञाय सहसा प्रत्युत्थाय गतं मुनेः पूजयामास विधिवन्नारदं सुरपूजितं जय जय श्रीमद्भागवते महापुराणे पारमस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने चतुर्थोऽध्याय श्रीबालकृष्णो चरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय हरये परमात्मने वृणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अथ पंचमोऽध्याय श्रीसूतवाचो अथ तं सुखमासेनो उपासीनं बृहक्षवाः देवर्षि प्राहि विप्रर्षि वीणां पाणिस्मयन्निव श्रीनारदवाचो पाराशर्यं महाभागो भवतश्चिदात्तना हरिदुच्यते शारीरम् आत्मा मानस एव वा जिज्ञासितं सुसम्पन्नम् अपि ते भवद्भुतमा कृतवान् भारतं यस्त्वं सर्वार्था परिबृंहितम् जिज्ञासितमधीतम च यत्तद्ब्रह्म सनातनम् तापि सोजस्यात्मानाम् कृतार्थम् इव प्रभो श्रीव्यासवाचो अस्त्येव मे सर्विदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधं वृक्षामहे त्वात्मभवात्मभूतम् स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परापरेशो मनसैव विश्वं सृजत्यपत्यति गुणैरसङ्गः त्वं पर्यटन्नर्क इवत्ति लोके मन्तश्चरो वायुरिवात्मसाक्षी परापरे ब्रह्मणि धर्मतो भृतैस्नातस्य मे न्यूनमलं विचक्ष्व श्रीनारद उवाचो भवतानुदप्रायो यशो भगवतो मलम् येनैवासो न तुस्येता मन्ये तद्दर्शनं किल यथा धर्मादयश्चार्था मुनवर्यानुकीर्तिताः तदा वासुदेवस्य महिमा ह्यनुवर्णितः नायद्वश्चितपदं हरिरिशो जगत्पवित्रं प्रगृहीत करहित तद्वायजं तीर्थमुसन्ति मानसा न यत्र हंसा निरमस्न्यो तद्वागिसर्गो जनतागि विप्लवो यस्मिन् प्रतिश्लोकमवद्भवत्यपि नामान्यन्तस्य संहितानि वक्षण्वन्ति गायन्ति गृह्णन्ति साधवा नैष्कर्म्यमप्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् पुनः पुनः शश्वतभद्रमीश्वरेण चार्पितं कर्म यदप्यकारणम् अथो महाभाग भवान् मोक्षको शुचिस्रवा सत्रतो धृतभृतः रुक्रमस्य किलमबन्धमुक्तैः समाधिनानुस्मरतद्विचिष्टितः ततोऽन्यथा किञ्चन यद्विवक्षतः पृथक्तसस्तत्कृतरूपनामभिः न कुत्रचित्त्वापि च दुःस्थितामतिर्लभेत भाता हदनौरिवास्पदम् जुगुप्सितं धर्मकृतेऽनुशासितः स्वभावरक्तस्य महान् प्रतिक्रमः यतो धर्म यदीतरः स्थितो न मन्यते तस्य निवारणं जनः विचक्षणोऽस्यार्हदेवेतुं विभो रणन्तपारस्य निवृत्तितः सुखमो प्रवर्धमानस्य गुणैर्नात्मनस्ततो भवान् दर्शय चेष्टितं विभो त्यक्त्वा सुधर्मं तृणाम्बुजं हरे भजन्न पक्कोदपति त्वयोधि यत्र क्वा भद्रमभूतमोश्चकें को वार्धयाप्तो भजतां तव तस्यैव हेतो प्रेतेत कोपितो न लभ्यते यद्भ्रमताप्यवर्धया लभ्यते दुःखवदन्यता सुखं कालेन सर्वत्र गभीररङ्गचा न वै जनो जातु कथञ्चनाव्रजे मुकुन्दसेव्याङ्गवदङ्ग संस्कृतिमो स्मरन् मुकुन्दाङ्ग्रयोत्पयुगुपहुपगुहनं पुनः विहातमुच्छेद सरसग्रहो यतः इदं विश्वं भगवान् वेतरो यतो जगत्स्थान निरोध संभवाः स्वयं वेदपमा तथापि वै प्रादेशमात्रं भवता प्रदर्शितः त्वमात्मनात्मानमवेभमोग्दृगो परस्य पुंसः परमात्मनः कला अजं प्रजातं जगदा शिवायतान् महानुभावप्युदयोधिगण्यताम्
इदं हि पुंसस्तपसस्तु तस्य वा पृष्ठस्य सूक्तस्य बुद्धिदत्तयोः चतुर्धा कविभिरनुरूपितो यदुत्तमसलोकगुणानुवर्णनम् अहं पुरातीत भवे भवं मुने दास्यातु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनः शुश्रूषणे प्रावृषि निर्विवीक्षिताम् ते वयमेताखिलचापलेर्भके दान्ते कतक्कीर्णकेनुवर्तिनी चक्रो कृपां यद्यपि तत्तुल्यदर्शना शुश्रूषमाणे मुनयोल्पभाषिणे ओच्छिष्टलेपाननुमोदितो द्विजैः सकस्य भुञ्जै तदपास्तकिल्बिषा एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवात्मरुचि प्रजायते तत्तान् वहं कृष्णकथा प्रगायतो मनुगृहेण श्रवणं मनोमरा श्रद्धयामेन पदं शृण्वता प्रियश्रवस्रङ्गममानुभद्रुजिः तस्मिस्तदा लब्धरुचिर्महामुने प्रियस्रवस्याखिलमतिर्मतमो ययाहमेतत्सदसत्त्वमायया पश्येम ये ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषका भृदु भरे विस्वनृतो मेनुसवं यशोमलम् संकीर्तमानं मुनिभिर्महात्मभिर्भक्तिप्रवृत्तात्मरजस्तमोपः तस्यैव मयं रक्तस्य प्रसक्तस्य हतैनसः श्रद्धदानस्य बालस्यादन्तस्यानाचरस्य च ज्ञानं गुह्यतं यत्तत् साक्षात् भगवतोदितमो अनुभोजन गमिष्यन्त्या कृपया दीनवत्सलाः येनैवाहं भगवतो वासुदेवस्य वेधसा मायानुभावमविदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मस्तापत्रे चिकित्सितमो यदीश्वरे भगवते कर्म ब्रह्मणि भावितम् आमयो यस्य भूतानां जायते येन सुब्रत तदेवायमयं द्रव्यं न पुनाते चिकित्सितम् एवं नृणां क्रियायोगाः सर्वे संसति हेतवा त एवात्मविनाशाय कल्पन्ते कल्पितः परः इदत्रोक्ते ते कर्मो भगवत्परितोषणम् ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितम् कुर्बाणायत्त कर्माणि भगवन् चित्सास्कृत गृह्णन्ति गृणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नायानुरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्याभिधानेनो मन्त्रमूर्तिं ममूर्तिकम् यजते यज्ञपुरुषं सम्यक् पुनः इमं स्वानिगमं ब्रह्मन्न वेद्यं मदनुष्ठितम् धार्मिज्ञानमैश्वर्यं स्वस्मेन् भावं जगेशव त्वपपद्यवसुतो त्वमप्यदभ्रसुतविश्रुतं विभो समाप्यते येन विदां बुभुस्थितम् आख्याहि दुःखैर्मुहुरर्दितात्मनां सङ्क्लेशनिर्वाणमुषन्ति नान्यथा जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे पंचमोत्सवः श्रीबालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओम नमो भगवते वासुदेवाय अथ षष्ठोऽध्यायः श्रीसूतवाचो एवं निशम्य भगवान् देवर्षिर्जन्म कर्म च भूयापप्रख्यतं ब्रह्मन् व्यासा सत्यवती सुतः श्रीव्यासुवाचो भिक्षुपरिविप्रवस्ते विज्ञाने दृष्टिविशस्तवा वर्तमानो वयस्याते तदा किं करोद्भवान् हरि ओं स्वयं भुवो कया वृत्त्या वर्तते ते परं वयः कथं चेदमुपस्त्राक्षे काले प्राप्ते कलेवर प्राक्कल्पविषयामेतां स्मृतिं ते सुरसत्तम ये स व्यवधात् काला एष सर्वनिराकृतिः श्रीनारदवाचो भिक्षुपरिविप्रवस्ते विज्ञाने चार्भिर्भ्रम वर्तमानो वयस्याते तत एतदकारशम् एकात्मजा मे जननी योषिन मूढा च किङ्करी मय्यात्मजेनन्यगतो जक्रे स्नेहानुबन्धन साश्वतन्त्रान् कल्पासीत् योगक्षेमं ममेक्षति ईशस्यैवसे लोको योषा दारुमयी यथा अहं च तद्ब्रह्मकुले उजित्वा सतपेक्षया दिग्देशकाला व्युत्पन्नो बालका पञ्चहायना एकदा नृगदाग्रेहात् दुह्यन्ति निशङ्कां पति सर्वोदसत्पदास्पृष्टा कृपणां कालचोदितः तदा तदहमीशस्यो भक्तानां समिभीप्सितः अनुग्रहं मन्यमाना प्रातिष्ठं दिशमुत्तरा स्फीताञ्चर्मदास्तत्रो पुरग्रामप्रजाकरान् खेटखरपटवाटीश्च वनन्योपवनानि च चित्तधातो विचित्रादान् निभन्नग्नभुजद्रुमान् जलाशयाक्षिवाजान् जलाशयाचिवाजला नलिनी सुरसेविताः चित्तस्वनैः पत्ररथैर्बिभ्रमरप्रियः नलवेणो सरस्तम्भः कुशकीचकगह्वरम् एक एवाति यातोः मतराक्षं विपनं महतो घोरं प्रतिभयाकारं किलो लोकशिवाञ्जिरम् परिश्रान्तेन्द्रियात्माहं तत्परीतो विभुक्षितः स्नात्वा भित्त्वा हृदयेनद्यात्प्रष्टो गतश्रमा तस्मिन् निर्मृजने दण्डे विप्लोधुस्पदा स्थितः
आत्मनात्मानमात्मस्थं यथा श्रुतमचिन्तय शरणां भोजं भावनर्जित चेतसा औदकण्ठ्या श्लोकलाक्षस्य यद्यसीन्मे हसनैर्हरिः प्रेमाति भरनिर्भिन्नो पुलकाङ्गोति निरुद्धः आनन्दसम्प्लवे लीनो नापश्यामुभयं मुने रूपं भगवतो यत्तनमनः कान्तं सुचापहम् अपश्यन् सहसोत्तस्ते वैक्लभ्या दुर्मना इव यत्यक्षुस्तदहं भूयः प्राणधाय मनोहृदे वीक्षमाणोऽपि नापश्यामवितृप्त इवातुरा एवं यदन्तं विजने माहागोचरो गिराम् गम्भीरा चक्षुणया वाचा सुचा प्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मां दृष्टुमिहार्हति अभिपक्वकषायाणां दुर्दर्शोऽहं कुयोगिनां सकृद यद् दर्शितं रूपं मेतत् कामायते नगो कामाचरकैः साधो सर्वान् भुञ्जति ह्यक्षया सत्सेवया दीर्घया ते जाता मयि दृढां मति हित्वावद्यामिमं लोकं गन्तामज्जनतामसि मतिर्मयि निबध्येयं न प्रवृत्तेत्कर्षितो प्रजा सर्गनिरोधोऽपि स्मृतिश्चामदनुग्रहात् एतावदुक्तो परराम तन्महद भूतं न बोलिं गमलिङ्गमीश्वरम् अहं च तस्मै महता महीयसे शीर्ष्णावनामं विदधेनुकं पिता नामानन्त सहतत्र पठन् गुह्यानि भद्रा विकृतानि च स्मरन् दाम्पर्यटस्थो इष्टमनागतस्प्रिया कालं प्रतीक्षन् विमदो विमत्सरः एवं दृष्टो मतिर्ब्रह्मन् न शक्तस्यामलात्मनः कालप्रादुर्भूत्काले तदित्सौदामनीयथा प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरभ्य कर्म निर्वाणो निबदत्पाञ्चभौतिका कल्पान्तो इदमादायो शयान्याभ्युस्मृतन्मदः शिशैशोरनो प्राणं विवशेन्तरहं विभो सहस्रो युगपर्यन्ते उत्था एतं सुरक्षतः हरिजमिश्रारजया प्राणेभ्योऽहं जजगिरे अन्तर्बहिश्च लोकान् स्त्रीन् पर्यभ्यस्तम् प्रदः अनुग्रहान् महाद्विष्णोरभिघात गतिक्वचित् देवदत्तामिमां वेदां स्वरब्रह्मो विभूजिताम् मूर्छयित्वा हरिकथां गायमानश्चराम्यहम् प्रगायतस्ववीर्याणि तीर्थपादस्प्रियस्रवाः आहूतयो मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातृचित्तानां मात्रा स्पर्शक्षया मुहुः भवचिन्तो प्लवो दृष्टो हरिचर्यानुवर्णना यमादिभ्रयोगपथैः कामलोभो हतो मुहुः मुकुन्दसेवया यत्तत्तदात्माध्यानसाम्यति सर्वं तद्माख्यातं यत्पृष्टोऽहं त्वया नघो जन्मकर्मरहस्यं मे भगवतः भवतश्चात्मतोषणा श्रीसूतवाचो एवं सम्भाष्य भगवान् नारदो उवास विसुतम् आमन्त्रवीणां रणयन् ययो यादुच्छ्रिको मुनिः अहो देवर्षिधन्नोऽयं यत्कीर्तिं शारङ्गधन्मनः गायन्माद्यन्निदं तन्त्र्या रमयत्यातुरं जगत् जय जय श्रीमद् भागवते महापुराणे पारमश्यां संहितायां प्रथमस्कन्धे व्यासनारद संवादे षष्ठोत्सव श्रीबालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओम नमो भगवते वासुदेवाय अथ सप्तमोऽध्यायः श्रीशौनकवाचो निर्गते नारदेशोतो भगवान् बादरायणः प्रतपा तद्विप्रीता तदा किं करोद्विभुः श्रीसूतवाचो ब्रह्मनद्यां सरस्वत्याम् आश्रमः पश्चिमे तटे सम्यक्प्राशयति प्रोक्ता ऋषीणां सत्रवर्धनः तस्मिन् स्वाश्रमे व्यासो बदरीखण्डमण्डिते आसीनोपवस्प्रस्य प्रणिदद्यो मनस्त्वया भक्तियोगेन मनसि सम्यक् प्रणहिते मले अपश्यत्य पुरुषं पूर्वं मायां जातदपाश्रया यया सम्मोहितो जीवो आत्मानं त्रिगुणात्मकम् करोऽपि मनुतेन रथं तत्कृतं चाभिपद्यते अनर्थोपशमं साक्षात् भक्तियोगं मधोक्षजे लोकस्याजानतो विद्वांश्चक्रेश्चात्तत्संहिता यस्यां वै श्रूयमाणायां कृष्टे परमपुरुषे भक्तिरुत्पद्यते पुंसा शोकमोहाभयावः ससंहितां भागवतीं कृत्वानुक्रम्य चात्मजमो सुखमध्यापयामाशा निवृत्ते निरतं मुने श्रीशौनक उवाचो सवै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वापरेति मे
सीतामात्मा रामा समभ्यस श्रीसूतवाचो आत्मा रामाश्चमुनयो निर्गन्ता अभिक्मे कुर्वन्त्याह हेतु किं भक्ते मिथ्या मित्थं भूतगृणो गुणो हरेर्गुणाक्षिप्तो मतिर्भगवान् बादरायणिः जगान् महदाख्यानां नित्यं विष्णो जनप्रिया परीक्षोऽथ राजरसे जन्मकरमप्यपाल विलापनम् संस्थां च पाण्डपुत्राणां भक्षे कृष्णाकथोदय यदा मृते कौरवसज्जयानां वीरश्रुतो वीरगतिं गतेषु प्रबोधरा विद्यगदा विमर्श भग्नोर्दण्डे धृतराष्ट्रपुत्रे भरतु प्रियं द्रोणऋतिष्पश्चन् कृष्णसुदानां सुपदां शिरांसि उपाहरद्विप्रियमेव तस्या जुगुप्सितं कर्म विगर्षयन्ति माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदारुरोद्वास्पकलाकुलाक्षी तां सान्त्वयन्नाह किरीटमाली तदा सुजस्ते प्रजामि भद्रे यद्ब्रह्मबन्धो आततायिनः गाण्डीवमुक्तैर्विषकैरुपाहरे त्वक्राम्य यस्नास्यसि दग्धपुत्र इति प्रियां बल्गुविचित्रजलपैः शशान्त्वेत्त्वाच्युतमित्रसूतः अन्वाद्रवद्दंसितवग्रधन्वा कपिध्वज गुरपुत्रं रथेन तमापतन्तं स विलक्ष्य दूरात् कुमारभूतविघ्नमना रथेन प्राणपरीक्षोरुर्भ्यां यावदगमं रुद्रभयाद्यतार्कः यदा शरणमात्मानं मैक्षत्सान्तववाचिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मज अथोपस्पृश्य शरणं सन्दधे तत्समाहितः अजानन्योपसंहारं प्राणकृक्ष उपस्थिते ततः प्रादुष्कृतमतेजः प्रचण्डं सर्वतो दिशम् प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः श्रीअर्जुनवाचो कृष्ट कृष्ट महाबाहो भक्तानाम् भयङ्करः त्वमेको दह्यमानानामपवर्गोऽसि संसृते त्वमाद्य पुरुषा साक्षात् ईश्वरः प्रगदे परः मायां यदस्य व्यचिक्षक्तिया कैवल्ये स्थितयात्मने स एव जीवलोकस्य माया मोहितचेतसः तस्य स्वेन वीर्येण श्रेयो धर्मादिलक्षणा तथायं चावतारास्ते भुवो भारज्यहिर्षया स्वानां जानन्यभावानामनोध्यानाय चासिर्गृहे किमदं स्वित्पितो वेदे देवदेवो न वेद्भ्यहम् सर्वतोमुखमायाते तेजा परमदारुणम् श्रीभगवान् वाचो वेत्तेत्थं द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितम् दैवासो वेदसंहारं प्राणबाध्य उपस्थिते नास्त्यान्यतमं किञ्चिदस्त्रं प्रत्यपकर्षणम् जयस्त्रतेज उन्नद्यामत्रज्ञोऽध्यत्रतेजसा श्रीसूतुवाचो श्रुत्वा भगवता प्रोक्तं फाल्गुनः पृष्ठवापस्तं परिक्रम्य ब्राह्म्यं ब्रह्माय सन्दधे संयत्यान्नोन्यभुयोस्ते सरसंवृते आवृत्य रौदशीकं च बप्रधातेर्गवन्निव तेजस्सुतयो स्त्रीन् लोकान् प्रधन्महम् दह्यमाना प्रजा सर्वासामतर्गमसंवसता प्रजोपप्लवमालक्ष्यो लोकभ्यतिकरं च तम् मत्तं च वासुदेवश्च सञ्जहारार्जुनोद्वयम् तत् आसाद्यतरसां दारुणं गौतमी सुतम् बबन्धामर्षताम्राक्षा पशुं रचनया यथा शिविरायो निशीतन्तं दाम्ना बद्ध्वा रिपुं बलात् अर्जुनं प्रकोपितो भगवान् अम्बुजेक्षणा मैनं पार्थार्चित्रातुं ब्रह्मबन्धोमिमं जये यो सावनागता सुप्ता नवधेन्नि शिवालकान् मत्तं प्रमत्तम् उन्मत्तं सुप्तं बालं स्त्रियं जडम् प्रपन्नं विरतं भीतं नारिपुं हन्ति धर्मवेत् प्राणान् यः परप्राणै प्रपुष्टात् घृणं खलु तद्वधस्तस्य हि श्रेयो यद्योषाद्यथा पुमान् प्रतिश्रुतम च भवता पाञ्चाल्ये श्रवणतो मम आहरित्यैश्वरस्तस्य यस्ते मानिनी पुत्रः तदसौबध्यतां पापो आतताप्यात्मबन्धुवा भर्तुश्च विप्रियं वीराकृतवानाकुलपांसः एवं परीक्षिता धर्मं पार्थं कृष्णेन नोदितः नैक्षद्दन्तं कुरस्वतं यद्यप्यात्मानं महान् अतोपेत्तो स्वाशिबिरं गोविन्दप्रियसारथे नवे दत्तं प्रियाय शोचन्त्या आत्मजान् हता तथा हृतं पशुपत पाशबद्धो मवाङ्मुखं करभजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोसुतं वामस्व भावा कृपया ननाम च उवाच चास्य हन्तस्यो बन्धनान् निंसते मुच्यतामेषा ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदा सविसर्गोपसंयमः हस्तग्रामश्च भवता शिक्षितो यदनुग्रहात् सा एषु भगवान् द्रोणप्रजारूपेण वर्तते तस्यात्मानोर्धं पत्न्यास्ते नन्वगाद्यारेषु कृपीः
ततो धर्मज्ञं महाभागो भवद्भिर्गैर्वं कुलमो व्रजनं नारदे प्राप्तं पूज्यं वन्द्यामभीक्षण सह मारोदीदस्य धरणिं गौतमीपति देवता अमृतवत्सार्तां रोदिम्यास्रो मुखिं मोहो यैः कोपिता ब्रह्मकुलं राजन्निरतात्पवे तत्कुलं प्रहत्यासो दानबन्धं सुचार्पिता श्रीसूतवाचो धर्मं न्यायं सकरुणं निर्लेकं समं महत् राजा धर्मचतो राज्ञा प्रत्यानद्यध्वचोद्युचा नकुलः स देवस्यो युवधानो धनञ्जयः भगवान् देवकी पुत्रो ये च नेय च योषितः तत्राह मरुस्तो भीमस्तस्य श्रेयान् वधस्मृतः नापुनश्चार्थे योह न सुप्तसिञ्जय विषम्भो भीमगतं द्रौपदास्तु चतुर्भुजः आलोक्यवदनं शक्योर्दमाहय सन्निव श्रीकृष्णवाचो ब्रह्मबन्धुर्न हन्तव्य आततायी बधार्णः मयैव भयमात्मानं परिवायानुशासन गुरुप्रसुतं सत्यं यत्तत्सान्त्वयतां प्रियाम् प्रियं च भीमसेनश्च पाञ्चाल्या मह्यमेव च सूतुवाचो श्रीसूतवाचो अर्जुनः स साज्ञायो हरिर्हाराधनासिना मणिं जहार मूर्धन्यं द्विजस्याः मूर्धजा विमुच्यो रसनाबद्धं बालहत्याहतप्रभम् तेजसा मणिनाहीनं शिबिरान् निरयापय वपनं द्रवणादानं स्थाननिर्यापणं तदा एषै ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिका पुत्रशोकातुरास्तर्वे पाण्डवाः साकृष्टया स्वानामृतानां यत्कृत्या चक्रोर्निर्हरणादिकम् जय जय श्रीमद्भागवते महापुराणे पारमस्यां संहितायां प्रथमस्कन्धे द्रोणनिग्रहो नाम सप्तमोऽध्यायः श्रीबालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओम नमो भगवते वासुदेवाय अथष्टमोऽध्याय श्रीसूत उवाच अहते सम्प्रेतानां स्वानाम् उदमुच्यताम् दातुं च कृष्णगङ्गायां पुरस्कृत्याय यो स्त्रियः ते निनियोदकम् सर्वे विलप्यो च वृषं पुनः आलुप्ता हरिपादाब्जारजा पूता सरिज्जले तत्रासीनं गुरुपतिं दृष्टा संसानुजमो गान्धारीं पुत्रशोकार्तां प्रतां कृष्णां च माधव सान्त्वयामासो मुनिभिर्हतृबन्धोक्षितार्पितान् मोदेशो कालस्य गतिं दर्शयन्न प्रतिक्रिया साधित्वात् जातशत्रोः साम्राज्यं कितबर्हृतम् खादित्वा चतो राज्ञा गजस्पर्श चतायुषा याजित्वा सुमेधिस्थं त्रिभिरुत्तमकल्पकैः सत्यजा पावनं दिक्षो चतमन्योरिवातनो आमन्तो पाणपुत्रांश्चो सैन्यो युद्धवसंयुतः वैपायनादिभिर्विप्रैः पूजितैः वृतिपूजिता गन्तुं कृतमतिर्ब्रह्मन् द्वारिकां रथमास्थितः अकुले मुत्तरां वयविह्वला श्री उत्तरोवाचो पाहि पाहि महायोगिं देवदेव जगत्पते नान्यं तदभयं पश्ये यत्र मृत्यो परस्परम् अभिद्रवति मामीशो सरस्तप्ता यशो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यता श्रीसूतुवाचो उपधार्योपचस्तस्या भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रौणेरस्त्रमबुध्यत तर्हि वातमुरुश्रेष्ठो पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तानालक्ष्यास्त्राण्युपादतो व्यसनं वीक्ष्य तत्तेषामनन्यविषयात्मनाम् दर्शनेन स्वास्त्रेण स्वानां रक्षां विदात्विभो अन्तस्था सर्वभूतानाम् आत्मा योगेश्वरो हरिः माया प्रणोदगर्भं वैराट्या कुरु तन्तवे यदप्यस्त्रं ब्रह्मशिरस्त्वमोघं च प्रतिक्रियम् वैष्णवं तेज आसाद्या समसाम्याद्विर्वृद्वः मामंस्ता हि दाश्चर्यं सर्वाश्चर्यं मयेच्युते यैदं माया देव्या सृजत्यापतिर्नृज ब्रह्मतेजोऽपि निर्मुक्तैरात्मजे सकृष्टया प्रयाणाभिमुखं कृष्णामिदमाः पृथा सति श्रीकुन्त्युवाचो नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतिः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितं माया चमनकाक्षन्नो मज्ञादोदकमभ्ययम् न लक्ष्यसे मूलदृशा नटो नाट्याधरो यथा तथा परमहंसानां मुनीनाम् अबलात्मनाम् योगविधानार्थं कथं वस्ये मही श्रिया कृष्णाय वासुदेवाय देवकी नन्दनाय च गोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये यथा ऋषिकेश खलेन देवकी कंसेन रोधा
चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथे नमोर्विपद्गणा विषाद्महाग्ने पुरुषाद दर्शना असत्सभायां वनवास कृच्छता मृधे मृधेने कमहारथास्ततो द्रोणस्तताश्च स्वहरे विरक्षिता सन्तु नासस्त्वत्तत्र तत्तो जगद्गुरो भवतो दर्शनं यत् स्यात् पुनरभवदर्शनं जन्मैश्वर्यसुतश्रीभिरेधुं मानमदः पुमान् दैवारत्याभिधातुं वै त्वाम किञ्चन गोचरम् नमो कञ्चन वित्तायो निवृत्तो गुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपदये नमः मन्ये त्वां कालमीशानम् अनादिनिधनं विभुम् समं चरन्तं सर्वत्र भूतानां यन्मिताक्कले न वेद कश्चित् भगवत्स्वीर्षितं तमेव मानसृणां विडम्बनम् नयस्य कश्चित् दैतोऽस्ति करेचित् द्वेष्यस्य यस्मिन् विषमापतिर्नृणाम् जन्म कर्मं च विश्वात्मनजस्यान्तर्तुरात्मनः त्रियं निर्षुयादस्तो तत्यत्यन्तविडम्बनाम् गोप्या ददे त्वयि कृता गजदाम तावत् याते दशासु कलिलान् सरसम्प्रभाक्षम् कं निनीय भवभावनया स्थितस्य रामं विमोहयतिभिरपि यद्विभेते केचिदाव्रजमजातं पुण्यश्लोकस्य कीर्तये यतो प्रियास्य वन्वाये मलयस्येव चन्दना अपरे वसुदेवस्यो देवक्यां याचितोऽभ्यगात् यस्तमस्य चेमायावधाय च सुरद्विषाम् भारावतारणान्ये भुवो नावयोधदे सीदन्त्या भूरिभारेण जातो यात्मा विवार्तितः भवेस्मिन् क्लिश्यमानानां विद्या कामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन श्रणवन्ति गायन्ति गणन्तभीक्षुतः स्मरन्ति नन्दन्ति तवेहितं जनाः एव पश्यन्ति चिरेण तापकं भवप्रवाहो परमं पदाम्बुजाम् अप्यत्यनस्त्वं स्वकृते हितप्रभो जिहाससे स्मृत्सुहृदोऽनुजीविनः तेषां नैचान्यत् भवता पदाम्बुजात् परायणं राजसु योजिताङ्गसा ये वयमनामरूपाभ्यां यदिभिः सा पाण्डवाः भवतो दर्शनं यर्हि हर्षिकाणामवेशितुः नेयं सोऽभ्यस्यते तत्रो यथेदानीं गदाधरः पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदास्पृद्या सुपक्कौषधविरुधा नाद्रिनद्युनद्यन्तो येदन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्तिस्वकेषु मे स्नेहपाशामि मम चिन्धें दृढं पाण्डुसवृष्णिषु त्वयि मेनन्य विषयाः मतिर्मधुपते सकृत तदेमुद्वहतात्मन्दा गङ्गे गङ्गौ बौघमुदन्वितये श्रीकृष्ण कृष्ण सकभ्रष्टरावनुद्युग्राजन्दवंशतहेनानपवर्गवीर्य गोविन्दगोदिजुदार्तिहरावतारा योगेश्वराखिलगुरो भगवन्नमस्ते श्रीसूतवाचो प्रथयेद्दं कल्पतये परिणूताखिलोदयः अन्नं जहाज वैकुण्ठो योमोहयन्निममाहया तां बाढमित्युपामन्त्रो प्रविश्चोग्गजसा भयम् श्रियश्चाचुपरं याश्चन्न प्रेम्णा राज्ञा निवारिता व्यासाद्यैरीश्वरैहाद्यैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपि इतिहासेनाबुध्यत सुचार्पितः आह राजा धर्मसुतश्चिन्तयन् सुहृदाम्बधम् प्रकृतेनात्मना विप्रा स्नेहमोहावशं गता अहो मे पश्चादाज्ञानं हृद्रूढं दुरात्मनः रक्यस्यैव देहश्चावहव्यो मे क्षौहिणीर्हता बालद्विस्वहनमित्रो पितृभ्रातः गुरुदवः नमेश्चानिर्यक्ष्या निर्यान्मोक्षो यपि वर्षायुतायुतैः नैनो राज्ञप्रजा भर्तुर्धर्मयुद्धेभ्यधो दिश्वाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणां मध्वनूनां द्रोहो योपासवितोत्थितः कर्मभिर्ग्रहमेधीयैर्नाहं कल्पो व्यपोहितो यथा पङ्केन पङ्काम्भसुरया वासुराकृतम् भूतहत्यां तदैवैकां न यज्ञैर्मष्टमर्हति जय जय श्रीमद्भागवते महापुराणे पारमश्यां संहितायां प्रथमस्कन्धे कुन्तिस्तुतिर्नानुतापो नाम अष्टमोऽध्यायः श्रीबालकृष्णो चरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः यदक्षरपदभ्रष्टं मात्राहीनं चेद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर बोले भागवत भगवान की जय श्री बालकृष्णलाल की जय शिशिनाथ प्यारे की जय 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 श्री राधे जय जय श्री राधे जय जय श्री राधे।